सीतापदे राम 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 राम। श्री राम नाम संकीर्तन की जय। गोपिका जीवन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम। हर हर नम पार्वती पति हर हर महादेवा सिद्धिविनायक स्वामी की जय। आंजनेय स्वामी की जय। सद्गुरु महाराज की जय। सर्वसाधमल की जय। प्रहलाद नारद पराशर पुंडरीक व्यास अम्बरीश शुक भीष्मदल रुक्मांगद अर्जुन वशिष्ठ विभीषण आदि पुण्यानि मान परम बाहोदान स्मरामि। सीता लक्ष्मण भरत शत्रुघ्न हनुमत समेत श्री रामचंद्र परब्रह्मणे नमः। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते वासुदेवाय। जन्मात्यस्य यदो अन्वयाति ततश्च अत्यशाभिज्ञस्वराट् तेने ब्रह्म हृदय आदि कवये तेने तेजो वारिं मृदां यदा विनिमय जन्मात्यस्य यदो अन्वयाति इतरतश्चार्थेष्वभिज्ञस्वराट् तेने ब्रह्म हृदय आदि कवये मुह्यन्ति यत्सूरयः तेजो वारिं मृदां यदा विनिमयः यत्र त्रिसर्गमृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्म प्रोजितकैतवो अत्र परमो निर्मत्सराणां सदां वेद्यं वास्तवम् अत्र वस्तु शिवदं तावत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परिरीश्वरः सत्योहृत्यावरुध्यते अत्र गतिभिः शुश्रूषिभिस्तक्षणात् निगमकल्पतरोर्गलितं फलं सुगमुखाद् अमृतत्रव संयुतं पिबत भागवतं रसमालयम् मुहुरहो रसिका भुवि भावुकाः मुहुरहो रसिका भुवि भावुकाः यं प्रव्रजन्तमनुपेदमपेदकृत्यं त्वयि पायनो विरहगादराजुहाव पुत्रेति तन्मयतया तरवो विनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि यस्मानुभावम् अखिलश्रुतिसारम् एकमध्यात्मदीपम् अदितिदर्शनं तमोन्तं संसारिणं करुणयाः पुराणगुह्यं तं व्याससूनुमुपयामि गुरुमुनिनां नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। नमः पंकजनाभाय नमः पंकजमालिने नमः पंकजनेत्राय नमस्ते पंकजाङ्घ्रे। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तं नमामि हरिं परम्। गोपिका जीवन स्मरण गोविंद गोविंद। ஸ்ரீபதியான சீதாராமுடைய பூர்ணானுகிற விசேஷத்தினால் நடந்து வரக்கூடிய இந்த மூலபுராண யஜ்ஞத்தில் 3வது நாள் பாராயணம் ஆரம்பம். 5வது ஸ்கந்தத்தோட பரத யோகீஸ்வரர் சரித்திரத்தோட பூர்த்தி பண்ணியிருக்கோம். பரத யோகீஸ்வரர் சரித்திரத்தோட பூர்த்தி பண்ணியிருக்கோம். அடுத்தது 14வது அத்தியாயத்தோட பூர்த்தி பண்ணியிருக்கோம். இப்போ 15வது அத்தியாயம் பாராயணம் பண்ணலாம். 5வது ஸ்கந்தம் 15வது அத்தியாயம். அது ஸ்ரீமத் பாகவதே பஞ்சமஸ்கந்தே அத பஞ்சதசோऽध्यायः श्रीशुकोवाच वरदस्य आत्मज सुमतिर्नामाभिहितो यमुह वाव केशत् पाखण्डिनः ऋषभपदवीम् अनुवर्तमानं चाणर्यः अवेद समां नादं देवतामस्ममनीषयः पापिकस्यः कलुः कल्पयिष्यन्ति तस्मद्वृत्तसेनायाम देवदाजिन्नाम पुत्राभवत् अतः सूर्यं तत्तनयोः देवत्यं नस्तदो देणमत्यं सदः परमेष्टि तस्यः सुवर्चलायां प्रदीह उपजातः या आत्मविद्याम् आज्ञायः स्वयं संसत्तुः महापुरुषमानसस्मार प्रतिहत सुवर्चलायां प्रतिहत्रातयस्त्रयः आसनिज्जागोविदा सोनवः प्रतिहत्तुः स्तुत्याम् अजभूमाणौ अजनिषादां पवनऋषिकुल्यायां उद्गीतस्ततः प्रस्तावः देवकुल्यायां प्रस्तावनियुत्सायां हृदयज आसीत् विभुर्विभो रत्यां च प्रदुषेणस्य तस्मान्नक्त आहुत्यं जज्ञे नक्तात् तृतीयपुत्रः गयोः राजऋषि प्रवर उदारश्रव अजायेद साक्षात् भगवतः विष्णुर्जगत्त्रिरक्षसया
गृहीत सत्त्वस्यः कडाग कड़ा आत्मवत्पादि रक्षणेन महापुरुषदां प्राप्तः स वै स्वधर्मेण प्रजापालन पोषण प्रेरण उपलालन अनुशासनं रक्षणेज्जातिना च भगवती महापुरुषे परापरे ब्रह्मणे सर्वात्मना अर्पित परमात्म रक्षणेन ब्रह्मविच्च चरणानुसेवया आपादितं भगवत् भक्ति योगेन चाभिक्षसः परिपापिता आदि सत्तमदिर उपरदानात्म्य आत्मनि स्वयं उपलप्यमानं मान ब्रह्मात्मा अनुभवो अभिनिरभिमान एवामणिम् अजूकवत् तस्यामं गातं पाण्डवैः पुरा विद उपघायन्ति कयं नृपकः प्रदियादिकर्मभिर्यज्वाभिमानी बहविद्धर्मगोप्ता समागतश्रीः सरस्वती सदा सत्सै भगव अन्यः भगवत्कलां हृदे यमप्रियसञ्जन् पर्यामुदा सदिः सत्याशिषो दक्षगण्यः सदिद्भिः यस्य प्रजानन्दुः तर आशिषो निराशिषो गुणवत् सस्नुदोषः गुणवत् सस्नुदोदाः चन्दांश कामस्य च यस्य कामन् दुदुहुराजहुरुर्हदो बलिं नृपाः प्रत्यञ्चितः युधिः धर्मेण विप्रः यदा शिशं षष्ठमंसं परित्य यशात्परे भावनात्परात्महमहोनिः मात्युत् गुरुसोम वेदे सत्ता विसुत्ता छल भक्तियोः समर्पित बल आजहार यत्प्रेरणात् बर्हिषि देवदिव्यंग मनुष्य वीर तृणमाविरिञ्च्यात् प्रियद सत्यः सह विस्पजेवः प्रीतः स्वयं प्रीतमाहात् कयस्य कयात् कयन्त्यां चित्रदः सुवदिर् अवरोधन इदत्रयः पुत्रः बभूव चित्ररथात् ऊर्णायां सम्राट् अजनिष्ठ तदा उत्कलायां मरिचिर् बिन्दुमत्यां बिन्दुमान् उदपत्यद तस्मात् सर्गायां मणुर्नाम अभवन् मदोः सुमनसि वीरव्रतस्तदो भोजाय मन्त्र प्रमन्तु जज्ञादे मन्तोः सत्यायं भवनस्तदो दूषणायां त्वष्टाजनिष्ठ त्वष्टविरचनायां विरजः विरजस्य सदजित् प्रवरमपुत्र सदं कन्या च विशुच्यां किल जादम तत्रायं श्लोकः प्रयव्रतं वंशमिमं विरजश्चर्मोद्भवः अवरुत्तात्यलं कीर्त्यः विष्णुः सुरगणं यदा इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां पंचमस्कन्धे प्रियव्रत वंशानुकीर्तनं नाम 15 अध्यायः। श्री हरि नमः शरण नमः गोपिका जमन स्मरण गोविंद गोविंद जय जानिकांत स्मरण जय जय राम राम आंजनेय स्वामी की जय। षोडश अध्यायः। राजवाच उक्तस्तया भूमण्डलायाम् अविशेषो यावदित्यस्तपति यत्र चासो ज्योतिषां गणेशचन्द्रमहापासः दृश्यते तत्रापि प्रियव्रतरथचरण परिघातिः शब्दभिः शब्दसिन्तव अवक्लुप्त यद एतस्याः शब्दत्वेव विशेषविकल्पस्तया भगवन् खलु सूचित एतदेव अखिलमहं माणुदुः लक्षणतश्च सर्वं विजिज्ञासामि भगवद् गुणमयः स्थूलरूपे आवेशितं मनुः सगुणे अभि सूक्ष्मतम आत्मज्योतिषि परेः ब्रह्मणि भगवति वासुदेवाख्यः समम् आवेशितं तदु हैदत् गुरुर्हर्षश्चानुवर्णयितुम् इति। ऋषिर्वाच अवे महाराज भगवतो माया गुण विभूतेः काष्ठं मनसा वशसा वा अधिगन्तमलं विभूतायुषापि पुरुषस्तस्मात् प्राधान्येनैव भूगोलक विशेषं नामरूपमाणलक्षणतो व्याख्यास्यामः। यो वायं तीवः कवले कमलकोशाप्यन्तरकोशो नियोजन विशालः समवर्तलो यदा पुष्करपत्रम् यस्मिन्नव वर्षाणि नवयोजन सहर्षायामान्यष्टभिर्मर्यादागिरिभिः सुविभक्तानि भवन्ति। सहर्षायामान्यष्टभिर्मर्यादागिरिभिः सुविभक्तानि भवन्ति। येषां मध्ये शिलाव्रतं नामप्यान्तरवर्षं यस्य नाभ्याम् अवस्थितः सर्वतः सौवर्णः कुलगिरिराजो मेरुद्वीपायां समुन्नः कर्णिकाभूतकुवलय कमलस्य भूर्तरिः त्वात्रिंशत् सहर्षयोजन विदतो मूलः 16 तावदन्तर्भूम्यां प्रविष्टः। उत्तरोत्तरेण इलावर्तं नीलश्वेतः शृङ्गवान् इति त्रयो रम्जिकहिरण्मय कुरुनाम वर्षाणां मर्यादागिर्यः प्राहायदा उपयदः शारदापतयो ते सहस्रप्रदव एकैकशः पूर्वस्मात् उत्तरो दशांशाधिकांशेन तारिके एव हसन्ति। एवं दक्षिणेन व्लावृतं निषदो हेमकूट हिमालय इति प्राहायदा यदा नीलातयो 5 योजनोच्छेद
हरिवर्ष किंपुरुष भारदानम यदा संख्यम तदेव तदेव इलाव्रतम अपरेण पूर्वेण च माल्यवत् खंदमादना वाणील ऋषदायदो ते सहस्रं तप्रददुः केतुमालपत्रास्पयोः निह्रेमाणं विदताते मन्तुरमेर्मन्तर सुवर्स्वः कुमुदः इत्यायुधयोजना विस्तारुन्नाः मेरुश्चतुर्दशम् अवष्टम्बगिरिय अपक्लुप्तः चतुर्श्वेदेषु चोदचुम्ब कदम्बन् यक्रोधश्चत्वारः पादवप्रवरः सपर्वतकेतवः इवादि सहस्रयोजनान्नाः योजनोन्नाहास्तावत् विडव विदतयः सदयोजनपरिणाहाः हरदाश्चत्वारः अयोमत्भिक्षुरसम् स्पृष्टजल यतु वस्पर्शित उपदेवगण ज्योतिष्पर्यानि स्वाभाविकानि भरतशव धारयन्ति देवोद्यानानि च भवन्ति चत्वारिनन्तरं चैत्रतम वैप्राजकं सर्वतोपत्रमिति येषु अमरपरिव्रडः सह सुरललना ललामयुधपदय उपदेवगणैरुपगीयमाणं महिमाणं किलं विहरन्ति महिमाणः किल विहरन्ति मन्दुरसङ्ग एकादश सदयोजनोत्तुङ्ग देवच्यूतशिरसो गिरिशखरस्थूलानि फलानि अमृतकल्पानि पतन्ति तेषां विसर्ज्यमाणानाम् आदिमधुरसुरभि सुगन्ति बहुल अरुणरोसो तेन अरुणोदा नाम नदी मन्दरगिरि शिखर निपतन्ति पूर्वेण लाव्रतम् उपप्लावयति यदुपजोषणात् भवान्या अणुचरिणम पुण्यजनवधूनाम् अवयवस्पर्श सुगन्धवादो दशयोजनं समन्तात् अणुवासयति एवं जम्बफलानाम् अत्युच्च निपात विशीर्णानाम् मनस्ति प्रायाणाम् इव काय निपानाम् रसेन जम्बुना वह नदी मेरुमन्तरशिखरात् 5 योजनात् आवणितले निबदन्ति दक्षिणेन आत्मानं यावदिलाव्रतम् उपस्यन्तयति तावदुभयोरपि रोदसौर्या मृत्तिका तत्रसिना अणुविद्यमानः वायुवार्क संयोग विभागेन सदा अमरलोहाभरणं जाम्बुनदं नाम सुवर्णं भवति यदहभाव विबुधादयः सह युवतिभिर्मुकुटखड्गखडिसूत्रात्याभरणरूपेण खलु धारयन्ति यस्तमः कदम्बः सुपार्श्वनिरूढो यास्तस्य कोडरेभ्यः विनिश्रुतः पञ्चायाम परिणाहाः पञ्चमधुधाराः सुपार्श्व शिखरात् पतन्त्यो अपरिणात्मनं यलाव्रतम् अनुमोदयन्ति याक्षुभयुञ्चानानां मुखनिर्वासितो वायुः समन्तात् शतयोजनम् अनुवासयति एवं कुमुदनिरूढय शतवत्सो नाम वटस्थस्य स्कन्धेभ्यः नीचीनाः वयोदधिः मधुकृत गुणान्नात्याम्बर शय्यासन आवरणादयः सर्वे एव कामदुःखानतः कुमुदाक्षात् उत्तरेण इलाव्रतम् उपयोजयन्ति यान् उपजुषाणानां न कदाचित् प्रजानं बलिफलितं क्लमस्वेद दौर्गन्त्य जरामय मृत्युशीतोष्ण वैपन्योव सर्गादयस्ताप विशेषा भवन्ति यावज्जीवं सुखम निरतिशयमेव कुरंग कुरर कुसुम्ब वैखंग त्रिकूट शिशिर पतंग रुचक यशदर्शिनी वास कपिल संग वैदुर्य चारुधीर हंसर्षभ नागकालंचरन नारदातयोर्विंशतिः गिरयोः मेरोः कर्णिकायाः इव केसरभूता मूलदेशे परिद अवक्लुप्तः जडरदेवकूडौ मेरुं पूर्वेण 18 योजन सहस्रम् उदगायतु 3 पदतुङ्को भवतः एवं अपरेण पवन पादयात्र दक्षिणेन कैलासकरवीरः प्रागायदावेवम् उत्तरदं स्त्रीशृङ्गं महरावष्टवीर्येदैः परिस्तृतम् अग्निरिव परितश्चकास्ति काञ्चनगिरिः मेरुर्मुत्तनि भगवतः आत्मयोनेर्मध्यत उपक्लुप्तां पुरीं 5 योजन साहस्रीं समचतुरस्रां साधुकम्बिं वर्धन्ति तामनु परितः लोकपालनम् अष्टानम यदा दिशम यदा रूपम तुरीयमानेन पुर अष्टावुपक्लुप्ताः श्री हरि नमः शर्म नमः गोपिका जीवनस्मरण गोविंद गोविंद अध सप्तदशोऽध्यायः श्रीशुकोवाच तत्र भगवतः यक्षात् श्रीशुकोवाच तत्र भगवतः साक्षात् यक्षलिङ्गस्य कृष्णविक्रमद वामपादाङ्गुष्ठनखनिर्भिन्न उत्पाण्डगडाः विवरेण अन्तःप्रविष्टा या बाह्य जलधारा तच्चरणपङ्कज वने जनम् अरुणकिञ्जल्को उपव्रंचिता अखिल जगत् अगमलाभो अवहो उपस्पर्शना अमला
साक्षात् भगवत् पदित्य अनुपलक्षित वचो अभिधीयमाण अधिमहदा कालिनः सूयुग सहस्रोपलक्षणेन दिवो मोत्तन्य अवदधार यत् विष्णुपदमाहुः यत्र भाववीरव्रतः उत्तानपादिः परमबाहोदास्मत् कुलते वदा चरणारविन्दोदकमिति याम् अनुसवणम् उत्कृष्यमाण भगवद्भक्तियोगेन अंदर हृदय औत्कण्ठ्य व्यवसाय अमिलित लोचन युगल कुट्मलम विकलितामलम बाष्पखलया अभिव्यज्य माणुराम फलक कुलघो अधुनाभि परमातरेण शिरसा बिभक्ति तद सप्त ऋषियस तत्र प्रभावाभिज्ञा यां ननु तपस आत्यंतिके सित्तिरे यदावति भगवति सर्वात्मनिः वासुदेवे अनुपरत भक्तियोग लाभे नैवोपेक्षिता यात्मात्मकतयो मुनि विभागतां मुमुक्षपयः स बहुमानम् अत्याभि जडाजुडैर्मुद्वहन्ति तदो अनेक सहस्रकोटि विमानानीक संकुल देवयानेन अवतरन्ति मंडलम आवार्य ब्रह्म सदने निबद्धति तद चतुर्थः विद्यमानः चतुर्दशम् अभिस्पन्दन्ति तदनदीपतिम् तदनदीपतिम् एव अभिनिवेशति सीतालघनन्तः चक्षुर्भद्रेदि सीतातः ब्रह्मसदनात् केसरा चलादिगिरि शिखरेभ्यः अधो अधः वर्षवन्ति गन्तमातनमुत्तसो पतित्वान्तरेण भद्रास वर्षं प्राच्यां दिशि सारसमुद्रम् अभिप्रविशति एवमाल्यवत् शिखराणि निष्पतन्ति ततः अणुपरदवेग केतुमालमपि चक्षुः प्रदिश्यां दिशि सरत्पतिं प्रविशति भद्रा चोत्तरतः मेरुशिरसः निबदितां गिरिशिखरात् शिखरम् अधिहाय गिरिशिखरम् शृंगपदः शृंगादवस्क्यन्दमाण उत्तरांस्तः गुरुनभिद उदिच्चां दिशि जलधिम् अभिप्रविशति तदैवालघनन्ता दक्षिणेन ब्रह्मसदनात् बहूनि गिरिघोडानि अतिक्रम्य हेमघोडान् अधिरभसं तररंहस लोडयन्ति भारतमपि वर्षं दक्षिणस्यां दिशि जलधिम् अभिप्रविशति यस्यां स्नानार्थं चागच्छत पुंस पदे पदे अश्वमेध राजसूयादीनां फलं न दुर्लभमिति अन्यच्च नदानत्यश्च वर्ष सन्ति पौषः मेर्वादिगिरिः दुहितरः सदसः तत्रापि भारतमेव वर्षं कर्मक्षेत्रम् अन्यान्य अष्टवर्षाणि स्वर्गनाम पुण्यशेषो भोगस्थानानि पौमणिः स्वर्गपदानि व्यपदिशन्ति येषु पुरुषाणाम् आयुर्वर्षाणां देवकल्पाणां नाहायुध प्राणानाम वज्रसंहरणं बलवयो मोदं प्रमोदिता महासौहृदं मिथुनव्यवाज अववर्ग वर्षत्रदैः गर्भकलत्राणं तत्रतुः त्रेधायुगसमः कालः वर्तते यत्र देवपतिः स्वैः गणनायकरे विहत महार्घण स्वर्गकुसुमस्तबक फलकेसलय श्रिया अणम्यमान विडप तदा विडपिबीर् उपसुम्भमाण रुचिर वारणाश्रमायदन वर्षगिरि द्रोणिषु ततः श्यामल जलाशयेषु विकच विविध नभ वडरुखा मोद मुदितराज हंस जलकुक्कुड हारंडव सारस चक्रवाहा मधुकरणिकराकृतिभिर् उपगोचितेषु जलक्रीडादिभिर् विचित्र विनोदैः सुललित सुरसुन्दरेण कामकलिल विलास हासलीला अवलोक कृष्णमणो दृष्टय स्वैरं विहरन्ति नवस्वभि वर्षेषु भगवन्नारायण महापुरुष पुरुषाणां तथा निग्रहाय आत्मतत्त्व व्यूहेन आत्मनात्यापि सन्निधीयते इलावृत्ते भगवान् भवः एक एव पुमान्नह्यन्यस्तत्रापरो निर्विशति भवान्यः सावनिमित्तज्ञः यत्प्रवेक्ष्यतः स्त्रीभावस्तत् पश्चात् पक्ष्यामि भवानीनाथिः श्रीगणार्पुद सहस्रैर अवरुध्यमानो भगवद चतुर्मूर्तिर् महापुरुषस्य दुर्यां तामसी मूर्तिं प्रकृतिमात्मनः संघर्षण संज्ञाम् आत्मसमाधिरूपेण सन्निधप्यैतत् अभिगृह्णन् भव उपधावति। श्री भगवानुवाच ओं नमो भगवते महापुरुषाय सर्वगुण संख्यानाय अनंताय व्यक्ताय नमः इति। भज भजन्या अरुणपादपङ्कजं भगस्य कृष्णस्य परं परायणम्
भक्तेष्फलं पाविदबोधपावनं भवाभहं त्वा भवभावमेश्वरं न यस्य माया गुणचित्तवृत्तिभे निरीक्षतो ह्यन्भविदृष्टिरज्यते एष यदा नो अजितमञ्जुरं हसं हस्तं न मन्येत जिघुषरात्मनः असदृशय प्रतिपादिमाययः शिवेव मद्वासवदाम्रलोचनः न नागवत्पार्श्वन ईशिरे ह्रियः यत्पादयोः स्पर्शनदर्शितेन्द्रियः यमोहरस्य स्थितिजन्म संयमं त्रिभिर्विहीनं यमनन्तरोषयः न वेदसिद्धात्मविभः क्वचित् स्थितम् वो मण्डलं वर्त सहस्रतामसु यस्यात्यम् आसीत् गुणविग्रहो महान् विज्ञानदृष्टिः भगवान् अजस् किल यत्सम्भवाहमत्रिवृतः स्वतेजसा वैखारिकं तामसमैन्द्रियं सृजे एदे पयं यस्य वशे महात्मनः स्थिता सहुन्ता एव सूत्रयन्त्रिताः महानहं वैकृत तामसेन्द्रियः सुजाम सर्वे वेदग्रहादिदं यन्निर्मितं गर्ह्यपि कर्मपर्वणि मायां जनो अयं गुणसर्गमोहितः न वेद निस्तारणं योगमञ्चसा तस्मै नमस्ते कलयोदयात्मने श्री हरे नमः शरण भगवो विगाचरण स्मरण गोविंद गोविंद अदाष्टादशोऽध्यायः श्रीशुवाच तदा च वत्रश्रव अष्टादशोऽध्यायः श्रीशुवाच तदा च वत्रश्रवणाम धर्मसुदस्तत्कुल पदये पुरुषपत्राश्ववर्षं वत्राश्ववर्षे साक्षात् भगवद वासुदेवस्य प्रियं धर्ममयं हयशेषाभिधानं परमेण समाधिना सन्निधाप्येदम् अभिगृह्णन्त उपधावन्ति वत्रश्रवसौचुः ओं नमो भगवते धर्माय आत्मविशोधनाय नम इति अहो विचित्रं भगवद्विशेषदं क्रान्तं जनो अयं हि विषन्न पश्यति जायन् असत्यर्हि विकर्मसेवेदं निर्हृत्य पुत्रं पितरं जिजीविषति वदन्ति विस्मं काव्यस्मनस्परं पश्यन्ति चात्यात्मविदौ विपश्यतः तदा विमुह्यन्ते तवाजमायः सुविस्मितं कृत्यमजं नदस्मितं विश्वद्वस्थानि निरोधकर्मते ह्यहत्र अग्निकृतं मत्याभावृतः अप्यभावृतः ह्यहत्र अङ्गीकृतम् अप्यभावृतः युक्तं नक्षत्रमक्तये कार्यकारणेः स्वल्पात्मनि व्यतिरिक्ते च वस्तुतः वेदां युगन्ते तमसा तिरस्कृतान् रसातलाप्यो तदुरङ्गविग्रहः प्रत्यादते वैः कवैः अभियाचते तस्मै नमस्ते अविदेहिताय इति हरिवर्षे चापि भगवन् नरहरिरूपेणास्ते तत्त्वग्रहण निमित्तम् उत्तरात्रापि दास्ये तत्तयितं रूपमहापुरुष गुणापाचन महाभागवतः तैत्यतानवकुलतीर्थीकरण शीलाचरितः प्रह्लादाव्यवदानानन्य भक्तियोगेन सह तद्वर्षपुरुषरूपास्ते इदं चोदाहरति ओं नमो भगवते नरसिंहाय नमस्तेजस्तेजसे आविराविर्भव न वज्रदंश कर्माशयन् रन्तय तमो ग्रसगस ओं स्वाहा अभयमात्मनि भूयिष्ठ ओं श्रौं स्वस्त्यस्तु विश्वस्य कालप्रसीदं ध्यायन्तु भूतानि शिवं विदोदीय मनश्चपत्रं वशिता तदोक्षजे आवेशितं न मदिरप्यहैतुके माहारधारात्मजवित्तबन्धुषु सङ्गो यदि स्यात् भगवत्प्रियेषु नः यः प्राणवृत्त्या परदुष्टात्मवर्ण सित्य तदुरान्न ततेन्द्रियप्रियः यत्सङ्गलप्तं निजवीर्यवैभवं तीर्थमहो संस्पृशतां हि मानसं हरत्यजो अन्तः श्रुतिभिर्गतो अङ्कजम क्व वै न सेवेद मुकुन्दविक्रमं यस्यास्ति भक्तिर्भगवत्यखिञ्चन सर्वैर्गुणैस्तत्र समासदे सुरः हरापभक्तस्य कुतो महद्गुणं मनोहृदे नासदि दावदो बहिः हरिः साक्षात् भगवान् शरीरिणम् आत्मजशनमिव दोयमीप्सितं यद्वा महंस्तं यदि सञ्चते गृहे तथा महत्त्वं वयसा दम्पतीनां तस्मात् रजोराग विषाद मंजू मानस्पृह भयदैन्यादि मूलम हेत्वा गृहं संस्कृति चक्रवालं नृसिंहपादं भजतो हुदो भयमिति खेदमालभिः भगवकामदेव स्वरूपेण लक्ष्म्यः प्रियचिकित्सयः प्रजापते दुहितॄणां पुत्रान् तत्वर्षपदिनं पुरुषायुषा अहोरात्र परिसंख्यानानां यासमगर्भ महापुरुष महास्त्र तेजसोत्पेजितं मनसां विध्वस्तः व्यवसवः संवत्सरन्ते विनिपतन्ति आदिवसुललितगतिविलास विलसितरुचिरहास लेस अवलोक लीलयः किञ्चित् उत्तम्पितं सुन्दरभ्रूमण्डलं सुभग मदनारविन्दश्रिया रमां रमयन् इन्द्रियाणि रमयते तद्भगवदोर्मायामयं रूपं परमसमाधियो किल रामादेविः संवत्सरस्य रात्रिषु प्रजापते दुहितृभिरुभयदहत्सु च तद्भर्तृभिरुवास्ते इदं चोदाहरति ओं ह्रां ह्रीं ह्रूं ओं नमो भगवते ऋषिकेशाय सर्वगुणविशेषैर्विलक्षितात्मने आहूतनं चित्तिनां
चेतसां विशेषाणां चाधिपतिये षोडश सकलया छन्दोमयाय अन्नमयाय अमृतमयाय सर्वमयाय सहसे ओजसे बलाय कांताय कामाय नमस्ते उभयत्र भूयात् श्रियव्रतेस्त्व ऋषिकेश्वरं स्वदो ह्यारात्यलोके पतिमाशासदे अन्यम दासं नदे वै परिपान्त्यपत्यं प्रियं धनायुंषि यदो अस्ततन्त्रः स वै पदे स्यात् उदोपयस्वयं समन्ततपादिपयातुरं जनम स एवेद रथा मिदोपयम नैवात्मलापादपि मञ्जते परम यातस्थिते पादसरोहार्कणं निगामयेत्साखिल कामलम्पडा तदेव आसीत्सिदं यिप्सितो अर्चितो यद्भक्तयाञ्च्या भगवन् प्रदप्यते मत्प्राप्त्या च सुरासुरातयस्तप्यन्त विक्रं तप ऐन्द्रियेदीयः तदे भवत्पादपरायणान् मां विन्तत्यहं तत्कृतया यदोचितं सत्त्वं मामप्युच्यत सत्त्वं ममाप्यच्युत शेष्णिवन्तितं कराम्बुजं यत्तदा ये सत्पदां पिबर्षिमां लक्ष्मणवरेण्यमायः क ईश्वरस्य ये हितुं ऊहितुं विभुरिति रम्यगच्छ भगवत्प्रियतमं मात्स्यम् अवताररूपं तत्पश्यपुरुषस्य मनो प्राक् प्रदर्शितं स इदानीमपि महदभक्तियोगेन आराधयतीदं चोदहरति ओं नमो भगवते प्रमुख्यतमाय नमः सत्पाय प्राणाय ओजसे सहसे बलाय महामत्स्याय नमः इति अन्तर्बहिश्चाखिल लोकपालकिर् अदुष्टरूपो विचरसूरस्वनः स ईश्वरस्त्वं यदम वशे अणयन् नाम्ना यतः तारमयीं नरस्त्रियं यं लोकपालकिलः मत्सरज्वरा हित्वा यदन्ताभिः पृथक् समेत्य च पादं न शेखर त्रिवदश्चतुष्पदः सरेशुभं स्थाणु यदत्र दृश्यते भवान् युगान्तार्णव ऊर्मिमालिनिः श्रोणिमिमाम् ओषधि वीरुदं दिदिं मया सहोरुक्रमदे अज अवोजसा तस्मै जगत्प्राणखणात्मने नम इति हिरण्मयाभिः भगवान् निवसति कूर्मधनं विप्राणस्तस्य तत्प्रियतमं तरुम् अर्यमा सह वर्षपुरुषः पितृगणाधिपति उपदापति मंत्रमिमं चाणुजपति ओं नमो भगवते अघुपाराय सर्वसत्त्वगुणविशेषणाय अणुपरक्षित स्थानाय नमः भस्मने नमो भूम्ने नमो नमो अवस्थानाय नमस्ते यत्रूपमेतन् यजमायि यत्पिदम् आत्मस्वरूपं बहुरूपरूपितं संख्यान यस्यास्ते यदोपलम्पनात् तस्मै नमस्ते अद्य पदे स्वरूपिणे सरायुधं श्वेतजम् अण्डजोत्पितं चराचरं देवर्षि पितृभूतमैत्रियं त्योकं क्षितिः शैलसरित्समुद्रं ग्रहक्षेत्याभिधेय एकः यस्मिन् असंख्येय विशेषनाम रूपकृतं कविभिः कल्पितेयम् संख्ययः तत्त्वदृशा पणीयते तस्मै नमः संख्यनिदर्शनाय इति उत्तरश्च गुरुषु भगवान् यज्ञपुरुषः कृतवराहरूप अस्ते तं तु देवी हैषा भूः सह कुरुभिरस्खलितं भक्तियोगेन उपदापति इमं च परमम् उपनिषदम् आवर्तयति ओं नमो भगवते मंत्रसत्त्वलिङ्गाय यक्षकृतवे महात्परावयवाय महापुरुषाय नमः कर्मशुक्लाय त्रिविहाय नमस्ते यस्य स्वरूपं कवयो विपच्यतः गुणेषु तादृशेव जातवेदसम्मत्तन्ति मत्ना मनसा तिदुक्षवो गूढं क्रियार्थिर्नम येदिदात्मने द्रव्यक्रिया ह्यत्पयनेश कर्तृभिर् माया गुणैर्वस्तु निरीक्षितात्मने अन्वीक्षया अंगादिशयात्मबुद्धिभिर् निरस्तमाया कृतये नमो नमः करोति विश्वस्थिति संयमोदयम् यस्यप्सितं नेप्सितं येक्षुदुर्गुणैः माया यदा यो ब्रह्मदे तदा स्वयं ब्राह्मणः नमस्ते गुणकर्म साक्षिणे प्रमथ्य दैत्यं प्रतिवारणं हृदय जो माम् असायः जगदादिसूरः कृत्वा कृतं श्रे निरगतोदन्वतः क्रीडान्निवेवः प्रणदास्मि तं विभुमिति श्री हरि नमः शर्म शरणं गोपिकाचरणस्मरणं गोविन्द गोविन्द अदि गुणविंशत्ययः श्रीशुवाच किं पुरुषवर्षे भगवन्तम् आदिपुरुषं लक्ष्मणाग्रजं सीताभिराम रामं तच्चरण सन्निकर्षाभिरतः परमबाहवदो हनुमान् सह किं पुरुषैरविरतं भक्तिरुपास्ते आशिषेणेन सह तन्दर्भिर् अणिहीयमाणं परमकल्याणं भद्र भगवत्कथां समुपशृणोति स्वयं चेदं कायति ओं नमो भगवते उत्तमस्वहाय नमः आर्यलक्षणशीलपरताय नमः उपशिक्षितात्मन उवासितलोकाय नमः साधुवादनिकर्षणाय नमः ब्रह्मण्यदेवाय महापुरुषाय महाराजाय नमः इति एतत् मात्रमेकं स्वदेशसत्त्वस्तुगुणव्यवस्थम्
प्रत्येक प्रशांतम सुदियोबलम प्रणम अनाम श्याणाम रूपम निरवत्य सुदियोबलम प्रणम श्याणाम रूपम निरत्यम निरहम प्रपत्य यतत्विशुद्ध अनुभव मात्रमेकं स्वदेश सत्वस्थ गुण व्यवस्थम प्रत्येक प्रशांतम सुदियोबलम प्रणम श्याणाम रूपम निरहम प्रपत्य मत्यावतारस्ते मत्य शिक्षणं रक्षोवता यैव न केवलं विभो उदन्यतः यत् स्यात् रमतः स्व आत्मनः सीताकृतानि वचनानि ईश्वरस्य नवेश आत्मात्मपदं सुहृत्तमः सक्तस्त्रिलोक्यं भगवान् वासुदेवः न स्त्रीकृतं कस्मलमश्नुवेद न लक्ष्मणं च विहादिमर्हति न जन्मनो न महदो न सौभगं न वाङ् न बुद्धिर्न आकृतिस्तोषहेतुः तैर्गद्वषष्टानपि नो वनौकसश्चकार सख्ये वद लक्ष्मणकृजः सुरासुरवाप्यद मानुषनरः नरः सर्वात्मनः यः सुहृदक्त्यम् उत्तमं भजेत रामं मनुजाकृतिं हरिं य उत्तरायण यत् कौसलान् दीपमिति भारदेवे कश्यहि भगवान् नारायणाख्य अकल्पान्तम् उपचितं धर्म ज्ञान वैराग्य ऐश्वर्य उपशमो परमात्मोपलम्बनम् अनुग्रहाय आत्मवदाम् अनुकम्पया तदो दभो अव्यक्तगतिश्चरति तं भगवन्नारदो वर्णाश्रमापदिभिः भारतीभिः प्रजाभिर्भगवत्प्रक्ताभ्यां साङ्ख्ययोगाभ्यां भगवत् अनुभावोपवर्णनं सावर्णिर उपदेक्ष्यमाणः परमभक्तिभावेन उपसरति इदं चाभिगृह्णाति ओं नमो भगवते उपशमशीलाय उपरदानात्म्याय नमो अकिञ्चन वित्ताय ऋषिऋषभाय नरनारायणाय परमहंस परमगुरवे आत्मरामाधिपतये नमो नमः इति गायति चेदं कर्तस्य सर्गादिषु यो न बध्यते न हन्यते देहगतो अपि दैहिकैः द्रष्टुर्नदृक्यस्य गुणैर्विदुच्यते तस्मै नमः आसक्तविविक्तसाक्षिणः इदं हि योगेश्वर योगनैपुणं हिरण्यकल्प भगवन् जहाद यत् यतन्तकाले त्वयि तद्गुणे मनोः भक्त्या तदिदोज्जित दुष्कलेवरः यदि हि कामुष्मिक कामलम्बडः स्वदेशधारशितनर्षिचिन्तयन् सङ्केतविद्वान् कुकलेवरात्ययात् यस्तस्य यत्नः श्रमयेव केवलं कुकलेवरात्ययात् यस्तस्य यत्नः श्रमयेव केवलं तन्न प्रभुत्वं कुकलेवरार्पितां तन्माय्या अहं ममताम् अदोक्षज पिन्त्याम येनासु वयम सुदुर्भेताम वेदे हि योगमत्वयिनः स्वभावमिति भारतीयाभ्यस्मिन् वर्षे सरिचैलः सन्ति बहवो मलयोः मङ्गलप्रस्थो मैनगस्त्रिकूटगुरुषभ कूडककोल्लकः सख्योः देवगिरि ऋष्यमुख श्रीशैलः वेङ्गुडमहेन्द्रो वारिदारो विन्त्यः सुक्तिमान् वृक्षगिरिः वारियात्रो द्रोणश्चित्रकूडो गोवर्तन रैवतक खगुबो नीलो गोकामुख इंद्रकीलः कामगिरिरिति चान्यच्च शतसहस्रशः शैलस्तेषां निदम्ब प्रभवा नतानत्यश्च सन्त्य संख्यातः एतासाम् अभो भारत्यः प्रजा नामभिर्येव पुनन्तीनाम् आत्मा च उपस्पृशन्ति आत्मना च उपस्पृशन्ति चन्द्रवसा ताम्रवर्णि अवडोदकृतमाला वैहायसी कावेरी वेणी अयस्विनी सर्गावत्ता तुंगभद्रा कृष्णार्वेण्या भीमरती गोदावरी विनित्या पयोष्णि ताभिरेव सरस नर्मदा चर्मन्वती सिन्धुरन्तः श्रवणश्च अदोन्महानदी वेदस्मृति ऋषिकुल्या त्रिसामा कौशिकी मंदाकिनी यमुना सरस्वती त्रिशुत्वती गोमती सरयू रोदस्वती सप्तवती सुषोमा सतत्र चंद्रभागा मरुत्वृदा वितस्ता असिग्नि विश्वेति महानत्यः एतासाम् अभो भारत्यः प्रजा नामभिर्येव पुनन्तीनाम् आत्मना च उपस्पृशन्ति चन्द्रवसा ताम्रवर्णे अवडोदा कृतमाला वैहायसी कावेरी वेणी पयस्विनी शक्रावत्ता तुंगभद्रा कृष्णावेण्या भीमरती गोदावरी निर्वन्त्या पयोष्णिताभिरेव सुरसा नर्मदा चर्मन्वती सिन्धुरन्तः श्रवणश्च अदो महानदी वेदस्पति ऋषिकुल्या त्रिसामा कौशिकी मंदाकिनी यमुना सरस्वती त्रिशत्वती गोमती सरयू रोदस्वती सप्तवती सुषोमा सतत्र चंद्रभागा मरुत्वृदा वितस्ता सिक्ति विश्वेदि महानद्यः अस्मिन्नेव वर्षे पुरुषैर्लब्धजन्मभिः शुक्ललोहित कृष्णवर्णेन स्वारब्धेन कर्मणः दिव्यमानुष नारकगतयो बह्व्य आत्मनः अणुपूर्वेण सर्वाह्येव सर्वेषां विधीयन्ते यदा वर्णविधानम् अववर्गश्चापि भवति यो असो भगवतिः सर्वभूतात्मन्यात्मने सर्वभूतात्मन्यानात्म्ये अनिरुक्त अनिलयने परमात्मने वासुदेवे अनिल निमित्त भक्तियोः लक्षणो नानागति निमित्त अविद्या क्रांतिरन्तरद्वारेण यदा हि महापुरुष प्रसंगः एतदेव हि देवा गायन्ति अहो अमीशं किमहारि स्ववर्णं प्रसन्न येषं स्विदुद स्वयं हरिः ये जन्म तप्तं चषुः भारताचिरे मुकुन्द सेवावैकं स्पृहाहीनः किं दुष्करिणः
हृदिभिस्तवो हृदय दानादिभिर्वा द्विजयेन पल्गुना नयत्र नारायण पादपङ्कज स्मृतिः प्रमुष्टादि शयेन्द्रियोत्सवात् कल्पायुषं स्थान जयात् पुनर्भवात् क्षणायुषं भारतपूजयो वरम् क्षणेन मर्त्येन कृतं मनस्विनः संयस्य संयान्त्यवयं पदं हरिः न यत्र वैकुण्ठकथा सुधापका न सा तव भागवतस्तदाश्रयः न यत्र यज्ञेशमः महोत्सवः सुरेशलोहो अभिनवैसेव्यताम् रत्नरुजादिस्तुहे च दन्तवो ज्ञानक्रियाद्रव्यकलापसम्भृताम् अवैयतेरन्नं पुनर्भवाय द्वे वयो वनोघायव यान्ति पन्तनम् येषत्तया वर्षिषिभाघोषोह्यभिर्निरुक्तमिष्टं वेदिमन्त्रवस्तुतः एकप्रकृतं नामभिराहुदो प्रश्नातिपूर्णः स्वयम् आशिषं प्रभुः सत्यं सत्यत्तिदमर्तिदो वर्णगृणं नैवार्तदो यत् पुनरत्तिदा यदः स्वयं विदत्ते भजताम् अनिच्छताम् इच्छाभिधानं निजपादपल्लवम् यत्यत्र न स्वर्गसुखावशेषितं श्रेष्ठस्य सूक्तस्य कृतस्य शोभनं देनाजनाभिः स्मृतिर्मज्जन्म न स्यात् वर्षे हरिर्यत् भजतां शं तनोति श्रीशुवाच जम्बुद्वीपस्य च राजन उपद्वीपानष्टौ हैग उपदिशन्ति अस्वान्वेषण इमां महिम परितः नगनदि निगनद् इमां महिं परितः निगनद्भिः उपकल्पितान् तत्यथा स्वर्णप्रस्थस्य चन्द्रशुक्ल आवर्तन रमणको मन्दरहरिणः पाञ्चजन्य सिंहलङ्केति एवं तव भारतोत्तमः जम्बुद्वीप वर्षविभागो यदोपदेशम् उपवर्णितः इति श्री हरि नमः शरण महगोपिकाजुमनस्मृगोविन्द अदविं सद्यः श्री सुगवाच अदपरं प्रक्षादिनं प्रमाणलक्षण संस्थानतः वर्षविभाग उपवर्ण्यते जम्बुद्वीप अयम यावत् प्रमाण विस्तारस्तावदा शारोददिना परिवेष्टितो यतः मेरु जम्बाक्येन लवणो दधिरवि तदो त्रिगुणविशालेन प्रक्षाख्येन परिक्षिप्तो यथा परिगा वाक्योपवनेन रक्षो जम्बु प्रमाणो त्रिवाक्याघरो हिरण्मयोवत्यदः यदाग्निरुपास्तेः शब्दजिह्वस्तस्य अधिपतिः प्रियव्रतात्मज युत्मजिह्वः स्वन्त्वेपं शब्दवर्षाणि विभज्यः शब्दवर्षणामप्यात्मजेभ्य आहलीय स्वयम् आत्मयोगेन उपरराम शिवं यवसं सुभद्रं शान्तं क्षेम अमृतम् अभयम् इति वर्षाणि देशगिरियोः नत्यस्य सप्तैव अभिज्ञातः मणिगूढवज्रकुड इन्द्रसेनः ज्योतिष्मान् सुपर्णः हिरण्यष्टिवो मेघमाल इति सेतुशैलः रुणः नृम्ना आङ्गिरसि सावित्री सुप्रभात ऋतं परा सत्यं परा इति महानत्य यासां जलपस्पर्शन विदूत रजस्तमस हंसपदङ्गोत्पायन सत्याङ्ग संज्ञश्चत्वारो वर्णः सहर्षयशो विबुधोपमम् असन्दर्शनं प्रजनन स्वर्गद्वारं त्रयः विद्यया भगवन्तं त्रयीमयं सूर्यमात्मानं यजन्ते प्रत्नस्थ विष्णुरूपं यत् सत्यस्य ब्रह्मणः अमृतस्य प्रत्यश्च सूर्यमात्मानं मीमहीति रक्षादिषु पञ्चसु पुरुषाणाम् आयुरिन्द्रियम् ओजः सहो बलं बुद्धिर्विक्रमः इति च सर्वेषाम् औत्पत्तिः सिद्धिरविशेषेण वर्तते लक्षः स्वसमानेन इक्षुरसोदेन आवृतो यदा तदा द्विभाभिः साल्मलो त्रिगुणविशालः समानेन सुरेदना प्रतः परिवृङ्क्ते यत्र वै साल्मली रक्षायामयस्यां भावः किल निलयमाहुर्भगवतश्चन्दस्तुतः पदत्रिराजस्य सा द्वीपहोदये उपलक्ष्यते तद्वीपाधिपतिः प्रियव्रतात्मजो यज्ञभाः स्वसुतेभ्यः शब्दभ्यस्तान्नामानि शब्दवर्षाणि व्यभजत् सुरोचनं सौमनस्य रमणकं देववर्षं पारिभद्राम् आप्यायनम् अभिज्ञातविधि देशवर्षात्रयो नत्यश्च शब्दैव अभिज्ञातः स्वरसः सदशृङ्गो वामदेव कुन्दः मुकुन्दः पुष्पवर्ष सहर्षश्रुतिरिति अनुमतिः सिनीबालिः सरस्वती गुः रजनी नन्ताराखेति तत्वर्षपुरुषः सुधर वीर्यतर वसुन्धरे शन्दर संज्ञा भगवन्तं देवमयं सोमम् आत्मानं देवेदेन जयजन्ते सुगोभिः पितृदेवेभ्यः विभजन कृष्णशुक्लयोः प्रजानां सर्वासां राजान्त सोमो न आस्विति एवं सुरदत्त बहिस्तत् द्विगुण समाने नाव्रतः कृतो तेन यदा पूर्वं कुशत्वेप यस्मिन् कुशस्तम्भो देवहृदस्तत्वेपाख्याकरो जरण इवापरः स्वसत्पुरोचिषा
स्वषष्परो शिशादिशः विराजयति तत्तेवपतिः प्रियव्रतः राजन् हिरण्यरोधः हिरण्यरेदो नाम स्वमत्येवं शब्दभ्यः स्वपुत्रेभ्यः यदा बाहं विपच्य स्वयं तवादिष्टत वसुधान रुचिना अभिगुप्तस्तुत्य यद विविक्तवामदेवानामप्यः तेषां वर्षेषु सीमागिरियो अत्यष्टाभिज्ञातः शब्दशब्दैव चक्रचतुर्शृङ्ग कपिलचित्रकूटो देवानीः उत्परोमा प्रवीण इति रसगुल्य मधुगुल्य मित्रबिन्द सुधबिन्दः देवकल्पत्वदच्युता मन्द्रमालेति व्यासं पयोभिः कुशत्तीवो कुशः कुशलकोपिताभियुक्त कुलकसंज्ञा भगवन्तं जातवेदसरूपिणं कर्मकौशलेन यजन्ते परस्य ब्रह्मणः साक्षात् जातवेदोऽसि अव्यवट् देवानां पुरुषाङ्गाणां यज्ञेन पुरुषं यजेति तदा कृतोदद्बहिः क्रौञ्चप्त्वेवो त्रिगुणः स्वमानिनः क्षीरोदेन परिदोपक्लुप्तो हृदा यदा कुशत्वेवो कृतोदेन यस्मिन् क्रौञ्चः नामः पर्वतराजो देवनाम निर्वर्तक अस्ते यो असौ गुह प्रहरणोन्मदित निदम्ब कुञ्चाभिः क्षीरोदेन आसिज्यमानो भगवतवर्णेन अभिगुप्तो विभयो बभूव तस्मिन् अभिप्रयोवृतः कृतपृष्ठनामाधिपतिः स्वे त्वेभिः वर्षाणिः शब्दविभज्य तेषु पुत्रनामसु शब्दः रिक्तादान्य स्पर्शभान् निवेश्य स्वयं भगवान् भगवतः परमकल्याण आत्मबोधस्य हरिचरणरविन्दम् उपचकाम आमो मधुरुहो मेघपृष्ठसुधामः प्राजुष्टः लोहितार्णो वनस्पतिरिति कृतपृष्ठसुधास्तेषां वर्षगिरियः शब्दशब्दैव तत्यश्चाभिख्यातः शुक्लः वर्तमानो भोजनोपवर्षिणो नन्दुः नन्तनः सर्वतोपत्र इति अभय अमृतौघ आदिका तीर्थवति मृत्युरो भवति पवित्रवति शुक्लेदिः व्यासमम्बः पवित्रम् अमलम् उभयुञ्चानः पुरुष ऋषभ द्रविणदेवः संज्ञा वर्षपुरुषावो मयं देवमवां पूर्णेन अञ्चलिना यजन्ते आबहवर्षविद्यहस्तपुणन्तिर्भूर्भुवस्सुवः दानः पुनिताम् इव अग्निः स्पृशताम् आत्मना भव इति स्पृशताम् आत्मना भव इति एवं परस्तात् क्षीरोदात् परितः उपवेशितः सागत्वेव त्वात्रिंशल्लक्षयोजनायाम समानेन च तदिमण्डोदयेन परितो यस्मिन् साहो नाम महिरुकिग स्वक्षत्रव्यपदेशको यस्यः महासुरभिस्कन्दस्तम देवम् अनुवासयति तस्यापि प्रयव्रत एवादिपतिर्नाम्नः वेदादितिः स्वाभिः विभज्य शब्दवर्षाणि पुत्रनामानि देशस्वात्मजान् पुरोजवं मनोजव पवमान तोम्रादीक चित्ररेव बहुरूप विश्वधारसंज्ञान् निताप्य अधिपतिन् स्वयं भगवत्यनन्त आवेशितं वदिस्तपोवनं तैवेश वेदेशं वर्षमर्यादा गिरियो न तस्य शब्दैव ईशान पुरुषुङ्ग बलभद्र सदकेशर सहस्रशोधो देवपालो महानस इति अनघ आयुद्ध उभयस्पृष्टिर अपराजिता पंचपदी सहस्रश्रुति निजत्रतिरिति तत्पर्षव्रत सत्यव्रत दानव्रत अणुव्रतदामाणुः भगवन्तं वायुवात्मकं प्राणायाम विदूतरजस्तमस परमसमाधिना यजन्ते अन्धप्रविश्य बोधनयो विभूत्यात्मकेतुभिः अन्तर्जामेश्वरः साक्षात्पादनो यत्वशे स्फुटम् एवमेव तदिमण्डोदात् परतः पुष्करत्विवस्ततो त्रिगुणायाम समन्ततः उपकल्पितः समानेन स्वातुतकेन समुद्रेण बहिरावृतो यस्मिन् बृहत् पुष्करं ज्वलन सिगा अमलकनक पत्रायुधायुधं भवतः कमलासनस्याध्यासनं परिकल्पितं तत्तेव मध्ये मानसत्राणामीक एवार्वाचीन पराचीन वर्षयोर् मर्यादाचलो आयुधयोजनो छायायामो यत्र सदस्रसु दक्षुः चत्वारि पुराणि लोकपालानाम् इन्द्रादीनां यदुपरिष्टात् सूर्यरथस्य मेरं परिभ्रमद संवत्सरात्मकं चक्रं देवानाम् अहोरात्राप्यं परिभ्रमति तत्तेवस्याधिपतिः प्रियव्रतवेदिहोत्रः नामैतस्यात्मजौ रामणगदातिकिनामाणः वर्षपति नियुज्य स स्वयं पूर्वजगत् भगवत् कर्मशील एवास्ते तत्वर्षपुरुष भगवन्तं ब्रह्मरूपिणं सकर्मकेन कर्मण आराधयन्तीदं चोदाहरन्ति यत् कर्ममयं लिङ्गं ब्रह्मलिङ्गं जनो अर्चयेत् एकान्तमत्मयं शान्तं तस्मै भगवते नमः इति ऋषिर्वाच तदा परस्तात् लोकालोक नामाचलो
लोहालोहयोरन्तराले परदोपक्षिप्तः यावन्मानसोत्तरं मेर्वोरन्तरं दावति भूमिः काञ्चन्यञ्जान् आदर्शदलोपमा यस्यां प्रहितः पदात्तो न कथञ्चित् पुनः प्रत्युपलभ्यते तस्मात् सर्वसत्त्वपरिहृता आसीत् लोहालोह इति समाख्या यदनेन अचलेन लोहालोहस्य अन्तर्वर्तिनावस्थाप्यते स लोहत्रयान्ते परिदयस्परेण विहितो यस्मात् सूर्यादीनां ध्रुवापवर्गाणां ज्योतिर्गणमगपस्तयो अर्वाचीनां स्त्रीलोहनाविदन् बाणा न कदाचित् पराचीन पवितुमुत्सहन्ते तावदुन्नः नायामः एतावलोहविन्यासो मौनरक्षणसंस्थाभिः विचिन्तितः कविभिः सदुः 50 कोटिगणितस्य लोहोलस्य तुरीयबाहो अयं लोहोलोहाचलः तत्परिष्टात् आत्मयोनिना अखिल जगत् गुरुणा अधिनिवेशिता ये तीरथ ऋषभः पुष्करचूडः वामनो अपराजितिः सकललोकस्थितिः हेतवः तेषां स्वविभूतिनाम लोकपालनं च विविध बीजोपब्रह्मणाय भगवान् परममहापुरुषो महाविभूतिपदिर् अन्तर्जाम्यात्मनः विशुद्ध सत्त्वम धर्म ज्ञानवैराग्य अष्टमहासित्युपलक्षणं विश्वक्सेनादिभिः स्वपार्षद प्रवरैः परिवारितो निजभुजदण्डिः सन्धारयमाणस्तस्मिन् गिरिवरे समन्तात् सकललोकस्वस्तय हस्ते आकल्पमेवं स्पेशं तद आकल्पमेवं वेशम् अदिशः भगवान् आत्मयोः मायया परिचित विविधलोह यात्रा गोविदायत्यर्थः यो अन्तर्विस्तार येद रहस्यलोक परिमाणमच्च व्याख्यातं यद् बहिर्लोह आलोकाचलत् यतः परस्तात् योगेश्वर गतिं विशुद्धमुदाहरन्ति अण्डमत्यगतः सूर्योत्याव भूम्योर्यदन्तरं सूर्य अण्डगोलयोर्मध्ये कोट्यः स्युः 55 हृदय अण्डयेष एतस्मिन् तदो मार्तण्डगिरि व्यपदेशः हिरण्यकल्पैः यत् हिरण्याण्डसमुद्भवः सूर्यनिः विपच्यन्ते दशः कं चौर्महि विविधा स्वर्गापवर्गौ नरकः रसौ कंसिच्च सर्वसः देवदिर्जं मनुष्याणां सरिषभ सविरुदां सर्वजीवनिकायानां सूर्य आत्मा त्रिगेश्वरः श्री हरे नमः शर्म गोपिका जीवनस्मरण गोविन्द अदिएकविंशत्यः शिशुवाच एतावनेव भूपलयस्य सन्निवेशः प्रमाणलक्षणतो व्याख्यातः एतेन हि विधिवः मण्डलान्मानं तत्वितः उपदिशन्ति यतः त्रिदलयोर्निष्पावादीनां दे अन्तरेण अन्तरिक्षं तत्त्वयसन्तिदं यन्मत्यगतो भगवांस्तपदां आदपेन त्रिलोकं तदपत्यापवासयत्यात्मभासात् स एषः उदगयन दक्षिणायन वैशुवत संज्ञा अभिक्रान्त्यक्षेत्रीय समानाभिर्गतिभिरारोहणापरोहण समानस्थानेषु यदा सपणम् अभिपद्यमानः मकरादिषु राशिषु अहोरात्राणि तीर्घह्रस्वसामानानि विदत्ते यदा मेषतुलयोर्वर्तते तदा अहोरात्राणि समानानि भवन्ति यदा वृषभादिषु 50 राशिषु रक्षते तदा अन्येव वर्तन्ते ह्रसति च मास्यैकैका घटिकारात्रिषु यदा वृश्चिकादिषु 5 वर्तते तदा अहोरात्राणि विपर्ययानि भवन्ति यावत् दक्षिणायनमहानि वर्तन्ते यावत् उदगयनं रात्रयः एव नवकोट्य 150 योजनानाम् अणुसत्तरे गिरिपरिवर्तनस्य उपदिशन्ति तस्मिन् यन्त्रिं परिमपूर्वस्मान् मेरुर्देवदानिं नामः दक्षिणतः यां संयमणिं नामः पश्चात्पारुणिं निम्लोचने नाम उत्तरतः सौम्यं विभावरिं नामः तासूदयं मत्याह्नास्तमयं ऋषिधारणीति बोधनाम प्रवृत्तिनिवृत्तिं निमित्तानि हि समय विशेषेण मेरु चतुर्दशं तत्रत्यानां दिवसमत्यं गतः ये भासता आदित्यस्तपदि सव्येनाचलं दक्षिणेन करोति यत्रोदेति तस्यः समानसूत्रनिपाते निम्लोचति यत्र क्वचन
तेन अभिदापति तस्य हैष समानसूत्र निपातिः प्रस्वापयति तत्र कथं न पश्यन्ति एतं समनुपश्येरन् यदा चैन्द्रिया पुर्याः प्रचलति पञ्चदश कडिकाभिर्यां सवादकोटिद्वयं भोजनानां सात्वद्वादश लक्षणानि साधिकानि चोपयाति एवं गतः वारणीं सौम्यां ऐन्द्रियं च पुनस्ततान्त्य च अरः सोमादयोः नक्षत्रैः सह ज्योतिचक्रे समभ्युद्यन्ति सह वायुरुण्डोचन्ति एवं मुहूर्तेन 34 लक्ष योजनानि अष्टशताधिकानि सौरो अधस्त्रयमयो असौ सदस्रषु परिवर्तते पुरुषु यशैकं चक्रं द्वादशारम षण्यमिः श्रीनाभि संवत्सरात्मकं समामनन्ति तस्याक्षः मेरुर्मुत्तनिः कृतः मानसोत्तरे हृदे दरभागो यत्र द्वैप्रोदम रविरथचक्रम तैलयन्त्रचक्रवत् प्रमाण मानसोत्तरे गिरौ परिभ्रमति तस्मिन् अक्षकृतमूलः द्वितीयो अक्षस्तुर्यमानेन तस्मिदं तैलयन्त्र अक्षवत् ध्रुवे कृतो परिभागः अधनिरस्तो संत्रस्य लक्षयोजना यदस्तद्दुरीयं भागविशालस्तावान् अतिरथयुगो यत्र हयश्चन्तो नामाणः शब्द अरुणयोजना वहन्ति देवमादित्यं परस्तात् सविदुररुणः पश्चाश्च नियुक्तः सौत्यकर्मणि कलास्ते तदा बालिकिल्य ऋषयः अङ्गुष्ठपर्वमात्रः षष्टिसहस्राणि वरदसूर्यं सूक्तवाहाय नियुक्तः संस्तवन्ति तदान्यश्च ऋषयः गन्धर्व अप्सरसो नागग्रामण्यः याददान देवः इत्यैकैकसो गणाः शब्दशब्ददश मासि भगवन्तं सूर्यमात्मानं नानानामानः पृथक्कर्मभिर्द्वन्द्वश उपासते लक्षोत्तरं सातनवकोटि योजना परिवण्टनं भूवलयस्य क्षणेन सहव्युत्युत्तरं ते सहस्रयोजनानि स भुङ्क्ते योजनानि स भुङ्क्ते श्री हरे नमः गोविन्द अदत्वापिंशोऽध्यायः राजोवाच यदेतत् भगवदादित्यस्य राजोवाच यदेतत् भगवदादित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामद राशिनम् अभिमुखं प्रचलितं च प्रदक्षिणं भगवतो उपवर्णितम् अमुष्यं वयं कथम् अनुमीमहीति सहोवाच यदा कुलालचक्रेण प्रमदाम तथा शयानम पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेष्वाप्युपलभ्यमाणत्वादेवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुमुच्च प्रदक्षिणेन परिधावता सह परिधापमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिरन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलभ्यमाणत्वात् स एष भगवानादिपुरुषसेवः साक्षात् नारायणो लोकानां स्वस्ति आत्मनं त्रयमयं कर्म विशुद्धि निमित्तं कविभिरपि च वेदेन विजिज्ञास्यमाणत्वात् सदा पिपच्य सत्सु वसन्तादिषु ऋतुषु यतो भुजोषं ऋतुगुणान् विदधाति तमेदमेह पुरुषस्त्रयः विद्ययः वर्णाश्रमाचारानुपदा उच्चावचहे कर्मभिराम्नादिर्योगविधानश्च शक्तयः यजन्तो अञ्चसा श्रेयः समधिगच्छन्ति आदश एष आत्मनः लोहनम ज्ञावा पृथिव्योरन्तरेण नभो वलयस्य कालचक्रगतो द्वादश मासान् भुङ्क्ते राशिसंख्यान् संवत्सरावयवान् मासः पक्षद्वयं तिवानक्तं चेति सपादक्षद्वयम् उपदिशन्ति यावत् षष्ठवंशं पुञ्चेत सर्हि ऋषिरुद्य उपदिश्यते संवत्सरावयवः अथ च यावदात्तेन नवविद्यां प्रचलति तं कालमयनम् आशक्षते अथ च यावन्नवमण्डलं सहस्त्यावा पृथिव्योर्मण्डलाभ्यां हर्षेण सह पुञ्चेत तं कालं संवत्सरं परिवत्सरम् इडावत्सरम् अणुवत्सरं वत्सरमिति बाणुर्मान्त्यसैत्र्ये समगतिभिः समामनन्ति एवं चन्द्रमा अर्घगवस्तिभ्य उपरिष्टलक्षयोजनतः उपलभ्यमाणोऽर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं सपादक्षाभ्यां दिनेनैव पक्षभुक्तिम् अक्रचारी तदरगमनो भुङ्क्ते अध चावर्यमाणाभिश्च कलाभिरमराणां शीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षा परपक्षाभ्यां वेदन्बाण सर्वजीव
निवह प्राणो जीवशय्यम येगम नक्षत्रं त्रिंशतः मुहूर्तैर्मुङ्क्ते ये ये षोडशकलः पुरुष भगवन् मनोमयो अन्नमयो अवर्णमयो देवपुत्र मनुष्य बुध पशु पक्षी सरिसृप स्थिरतम प्राणाप्यायनं शीलत्पात् सर्वमय इति वर्णयन्ति तदोपरिष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरं दक्षिणे नैव कालायन ईश्वरयोजितानि सहाभिजिता अष्टाविंशतिः तदोपरिष्टात् उष्णा त्रिलक्षयोजनत उपलभ्यते परतः पश्चात् सहैव आर्कस्य शैत्यमान्त्य साम्य अभिगतिर् आर्कवच्चरति लोहणम नित्यता अनुकूलः एव प्रायेण वर्षयां चारेण अणुमीयते स वृष्टिविष्टम्ब रहोपशमनः वसनसो बुधः व्याख्यातस्तत अपरिष्टात् त्रिलक्षयोजनतोः बुधः सोमसूद उपलभ्यमानः प्रायेण शुभकृत्यदार्कात् वेदरिच्येदः तथादिपाता प्रायाण वृष्ट्यादि वयम् आशंसते अदवर्त्वमङ्गारको अभियोजन नक्षत्रीय उपलभ्यमानस्त्रिभिस्त्रिभिः पक्षिरेखैकशो राशिन् द्वादश अणुपुङ्क्ते यदि न वक्रेण अभिवर्तते प्रायेण अशुभ रहो आगशंसः अदोपरिष्टात् भगवान् बृहस्पतिरेखैकस्मिन् राशौ परिवत्सरं चरति यदि न च वक्रः स्यात् प्रायेण अनुकूलो ब्राह्मणकुलस्य तदोपरिष्टात् योजन लक्षद्वयात् प्रदीयमानः शनैश्चरः एकैकस्मिन् राशौ त्रिंशन्मासान् विलम्बमानः सर्वान् एव अनुवर्त्येते तावद्भिः अणुवत्सरैः प्रागिनैः सर्वेषाम् अशान्तिकरः तद उत्तरस्मात् ऋषये 11 लक्षयोजनान्तरे उपलभ्यन्ते ये एव लोहनम समनुभावयन्तु भगवतो विष्णोर्यत्परमं पदं प्रदक्षिणं प्रक्रमन्ति। श्री हरे नमः। शर्म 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 गोपिका चरण स्मरण गोविंद गोविंद। श्री हरे नमः। श्री हरे नमः। श्री हरे नमः। गोपिका जीवन स्मरण गोविंद गोविंद। अदत्वाभिं सद्ययः राजोवाच यद् भगवता आदित्यस्य मेरुम ध्रुवं च प्रदक्षिणेन परिक्रामत राशिनाम् अभिमुखं प्रचलितं च प्रदक्षिणं भगवतो उपवर्णितम् आमुष्य वयं कथम् अणुमिमि ಇದು ಪರಿಚಯಿಸಿಲ್ಲ அடுத்த ஸ்லோகம் சரி அடுத்தது அதத்ரயம் சத்யः ಶ್ರೀಶುಗೋವಾಚ ಅತಸ್ಮಾತ್ ಪಾರದಸ್ತಯೋದೃಶ ಲಕ್ಷಯೋಜನ ಅಂತರतो ಯತ್ತತ್ ವಿಷ್ಣುಃ ಪರಮಂ ಪದಮ ಅಭಿವದಂತಿ ಯತ್ರ ಮಹಾಭಾಗವತ ಧ್ರುವಃ ಉತ್ಥಾನಪಾದಿರ್ ಅಗ್ನಿನೇಂದ್ರೇಣ ಪ್ರಜಾಪತಿನ ಕಶ್ಯಪೇನ ಧರ್ಮೇಣ ಚ ಸಮಕಾಲ ಯುಕ್ತಿಃ ಸ ಬಹುಮಾನಂ ದಕ್ಷಿಣತಃ ಕ್ರಿಯಮಾಣ ಇದಾनीम् ಅಭಿಃ ಕಲ್ಪಜೀವಿನಾಂ ಆಜೀವ್ಯ ಉವಾಸ್ತೆ तस्यैः अनुभाव उपपन्नितः स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनुविषेण अव्यक्त रंहसा भगवता हालिन भ्राम्यमाणानां स्थाणुरिवावष्टम्ब ईश्वरेण विहितः सस्वदवपासते यदा मेढस्तम्भः आक्रमणपशवः संयोजितस्त्रिभिः सवणिर्यथास्थानं मण्डलानि चरन्त्येवं बहना बृहदयः एतस्मिन् अन्तर्बहिर्योगेन कालचक्र आयोजितः ध्रुवं एवावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तं परिसङ्क्रमन्ते नभसि यदा मेघः स्येनादयो वायुवशः कर्मसारथयः परिवर्तन्ते एवं ज्योतिर्गणाः प्रगतिपुरुषसंयोगः अनुगृहीतः कर्मनिर्मितकतियो भुवि न पतन्ति केचन इदज्योतिरनेकं सुसुमारसंस्थानेन भगवद्वासुदेवस्यः योगधारणयाम् अनुवर्णयन्ति यस्य पुच्छक्रे अवाक्शिरसः कुण्डलीभूतदेहस्य ध्रुवः उपकल्पितस्तस्य लाङ्गूले प्रजापतिरग्निरेन्द्रो धर्म इति पुच्छमूले दाता विधाता च गट्यं शब्दऋषयः तस्य दक्षिणावर्त
कुण्डलीभूत शरीरस्य यान् उदगयनानि दक्षिणपार्श्वे तु नक्षत्रान् उपकल्पयन्ति दक्षिणायनानि तु सव्ये यदा सुकुमारस्य कुण्डलाभोः सन्निवेशस्य पार्श्वयोरुभयोरप्यवयवः समसंख्या भवन्ति पृष्ठे त्वचभीति आकाशगङ्गाचोदरतः पूर्व पुनर्वसु पुष्योः दक्षिणवामयोः श्रोण्योर् आत्रश्लेषे च दक्षिणवामयोः पश्चिमयो पादयोर् अभिजित् उत्तराषाढे दक्षिणवामयोर्नासिकयोर् यथासंख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर् लोचनयोर् धनिष्ठमूलं च दक्षिणवामयोः कर्णयोर् महादीन्यष्ट नक्षत्राणि दक्षिणायनानि वामपार्श्वमङ्गलिषु उयुञ्चेते तदैव मृगशीर्षादीन्यो उदगयनानि दक्षिणपार्श्वमङ्गलिषु प्रादुर्लम्ब्येन प्रयुञ्चेद सद्विषाज्येष्ठे स्कन्दयो दक्षिणवामयोर्न्यसेत् उत्तराहणावगस्ति रथराहणौ यमो मुखेषु चाङ्गारकः शनैश्चर उपस्थितिः बृहस्पतिः खगुरिः पक्षस्य आदित्यो हृदय नारायणो मनसि चन्द्रो नाप्याम् उषणा स्तनयोर् अश्विनौ बुधः प्राणापाणयो राहुर्कले केतवः सर्वाङ्गेषु रोमसु सर्वे दारागणाः एतद् भगवतो विष्णोः सर्वदेवतामयं रूपम् अहरहः सन्ध्यायामभ्रयतो वाक्यतो निरीक्षमाण उपदिष्टेत् नमो ज्योतिर्लोकाय कालायनाय अनिमिषां पदये महापुरुषाय अभिधीमहीति ग्रहक्षधारामयम् आदिदैविकं भावावहं मन्त्रकृतं त्रिकालं नमस्यद स्मरतो वा त्रिकालं नश्येद तत्कालजम् आशुपापं नश्येद तत्कालजम् आशुपापं ग्रहक्षधारामयम् आदिदैविकं पापापहं ग्रहक्षधारामयम् आदिदैविकं पापापहं मन्त्रकृतं त्रिकालं नमस्यद स्मरतो वा त्रिकालं नश्येद तत्कालजम् आशुपापं श्रीहरि नमः शरण नमः गोपिकाजन स्मरण गोविंद गोविंद अथ चतुर्विंशत्यः शेषगोवाच अधस्तात् सविदुर्योचनायुधे स्वर्बाणु नक्षत्रवच्चरदित्येके यो असु अमरत्वं ग्रहत्वं चालपदः भगवत् अनुकम्पया स्वयम् असुरावसतः सैमिकेयो ह्यदर्हस्य दादजन्मः कर्मणिः चोपरिष्टात् वक्ष्यामः यदस्तरणेः मण्डलं प्रदपदस्तत् विस्तरतो योजनायुधम् आचक्षते द्वादशसहस्रं सोमस्य त्रयोदशसहस्रं राहुर्यः पर्वणि तत् व्यवधानकृत् वैरणवन्तः सूर्यचन्द्रमसौ अभिधापति तन्निशं यो उपयत्रापि भगवदरक्षणाय प्रयुक्तं सुदर्शनं नाम बाहवदं दयितमस्त्रं तत्तेजसा दुर्भिषगं मुहुः परिवर्तमानम् अभ्यवस्थितो मुहूर्तम् उत्त्यजमानश्चकितहृदय आरादेव निवर्तते तत्तुपराहमिति वदन्ति लोकाः ततो अधस्तात् सिद्धचारणविद्यातरणं सदनानि तावन्मात्र एव ततो अधस्तात् यक्षरक्ष पिशाच प्रेतबोधगणानां विहराचिरम् अन्तरिक्षं यावत् वायुः प्रवादि यावन्मेघा उपलप्यन्ते तदा अधस्तात् चादुयोजनान्तरं इयं पृथिवी यावदहंस भासस्येन सुवर्णादय पदत्रिप्रवरा उत्पतन्ति दिहि उपवर्णितं भवेत् यदा सन्निवेशावस्थानम् अवनेरप्यतस्तात् शब्दभूविवरः यहिकशः योजनायुगान्तरेणायाम विस्तारेण उपक्लुप्ता अदलं विदलं सुतलं तलातलं महातलं रसातलं पातलमिति एतेषु पिलस्वर्गेषु स्वर्गात् अप्यधिकं कामभोगैश्वर्यानन्द विभूतिभिः सुसमृद्धं भवनोद्यान क्रीडविहारेषु तैत्यदानव
गात्रवेय नित्य प्रमुदित अनुरक्तम खड़त्रापत्य बंधु सुहृत अनुचर सुहृद अनुचर गृहपतिये ईश्वर ताप्य अप्रतिहत काम माया विनोद निवसन्ति येषु महाराज मयेनः माया विना विनिर्मिताः पुरोह नानामणि प्रभर प्रवेक विरचित विचित्र भवन प्राहार गोबर सभा चैत्य सद्भारा यदना सत्भारा यदनादिभिर्ना आकाशुरमिथुनं परावत सुखसारिका कीर्ण कृत्रिम भूमिभिर्विपरिस्पर गृहोत्तमैः समलङ्कृता चकासति उद्यानानि चादिधराम मन इन्द्रियाणन्तिभिः कुसुमफलस्तबक सुभग किसलया अपणत रुचिर किसलया अपणत रुचिरं विडपीनां अदाङ्गलिङ्गितानां श्रीभिः समिदन विविध विहङ्गम जलाशयानाम् अमलजलपूर्णनम जशकुलोल्लङ्घनं शुभिद नीर च कुमुद कवलय कक्लार नीलोद्बल लोहित सदपत्रादिपनेषु कृतनिकेतनानाम् एक विहाराकुलं मधुर वेदस्वनादिभिर् इन्द्रियोत्सवेर् अमरलोकश्रियम् अधिशयिताम् अमरलोकश्रियम् अधिशायितानि यत्र भावन्न भव भयम् अहोरात्रादिभिः कालविपाकिर् उपलक्ष्यते यत्र महाहि प्रबलशिरोमणयः सर्वं तमः प्रपातन्ते न वा येदेष वसतं दिव्यौषधिरसायन अन्नबाण स्नानादिभिर् आदयो व्याधियो बलिबलित जरादयश्च देहवैपन्यो दौर्गन्ध्यस्वेद क्लमक्लानिरिति वयो अस्वस्थाश्च अपस्थाश्च भवन्ति न हि देशम कल्याणानाम पर्वपतिः कुतश्चन मृत्युर्वणः भगवते यशश्चक्रापदेशात् यस्मिन् प्रविष्टे असुरवधूनां प्रायः पुंसवनानि वयादेव श्रपन्ति पतन्ति च अतः तले मयपुत्रः असुरः बलोः निवसति येन वा इह सृष्टाः षण्णवतिर्माया काश्चनात्यापि मायाविनः धारयन्ति यस्य च चुम्बमाणस्य मुखदस्त्रयः श्रीगणा वदपत्यन्तस्फैरिण्यः कामिन्यः पुंचल्यः इति वै बलायनम प्रविष्टं पुरुषं रसेन हाडवाक्येन साधयित्वा स्वविलास अवलोकन अनुरागस्मित संलभो उपगूहनादिभिः स्वैरं किलः रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरो अहमसित्व अहम् इत्यायुध महागजं बलम् आत्मानम् अभिमन्यमान कर्तते मदान्तैव तद अधस्तात्तवितले धारो भगवान् हाडकेश्वरः स्वपार्षदबोधगणाव्रतः प्रजापति सर्गो उपब्रह्मणाय भवो भवान्या सह मिथुनीभूत आस्ते यतः प्रवृत्ता सरित्प्रवरः हाडकी नाम भवयोर्वीर्यनः यत्र चित्रभानुर्मातृस्पणा समेत्यमान वोजसा पिपतिः तन्निष्ठ्योदं हाडकाख्यम सुवर्णं भूषणेन असुरेन्द्र अवरोधेषु पुरुषा सह पुरुषीभिः धारयन्ति पद अधस्तात् सुदले उदारश्रवाः पुण्यश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेन अदितेन् तप्तकायो भूत्वा बडवामनरूपेण पराक्षिप्तलोकत्रयो भगवत् अनुकम्पयैव पुनः प्रवेशितः इन्द्रादिषु अविद्यमानया सुसमृद्धया श्रियाभिजुष्टः स्वधर्मेण आराधयस्तमेव भगवन्तम् आराधनीयम् अवगतसात्वस आस्ते अधुनापि नो ये वैदत् साक्षात्कारो भूमितानस्य यतत् भगवत्यशेष जीवनिकायानां जीवबोधात्मबोधे परमात्मनि वासुदेवे तीर्थतमे पात्र भवपण्डे परया श्रद्धया परमादर समाहित मनसा संप्रतिपादितस्य साक्षात् अववर्गद्वारस्य यद्बिल नडीश्वर्यं यस्यः भावशुभ
शुद्धपतन प्रस्करणादिषु व्यवसः सकलनामापि गृह्णन् पुरुषः कर्मपन्तनमञ्जसा वितनोति यस्य हैव प्रतिपादनं मुमुक्षवोर् अन्यदैवोपलभन्ते दैवोपलभन्ते तद्भक्तानाम् आत्मवताम सर्वेषाम् आत्मदयैव न विहि भगवन्नूनम् आमुष्य अणुचक्राः यदुत पुनरात्मा अणुस्मृति मोषणं मायामय बहैश्वर्यम् एव दनुदेति यद्भगवतान् अधिकताञ्जो उपायेन यंशाचलेन अवहृतस्व शरीर अवशेषित लोकत्रयोपरणपाशश्च सम्प्रतिमुक्तः गिरितर्यां चापवित्त इति होवाच नूनं बतायं भगवान् अर्थेषु न निष्णादयो असाविन्द्रो यस्य सचिवो मन्त्राय वृत एकान्ततो बृहस्पतिस्तम् अधिहाय स्वयम् उपेन्द्रेण आत्मानम् अयाचत आत्मनश्चाशिषु नो एव तद्दास्यम् अधिगम्भीरवयसः कालस्य मन्वन्तर परिवृत्तम् कील्लोकत्रयम् इदं यस्यान्नुदास्यम् एवास्मत् पितामहः किल बभ्रे न तु स्वपितृयम् यदुताहुतो वयं पदं दीयमानं भगवतः परमिति भगवतो भरते खलु स्वपितरी तस्य महानुभावस्य अनुपदम् अमृजित कषायः को वास्मत्पितः परिहीन भगवदनुग्रह उपजिगमिषमिति दास्यानुचरितम् उपरिष्टात् विस्तरिष्यते यस्य भगवान् स्वयम् अखिल जगत् गुरुर्नारायणो द्वारिः कथापाणिर् अवतिष्ठते निज जन अनुकम्पित हृदयो येन अंगुष्ठेन पदा दशकन्तर्हो योजनायुधायुधम् दिग्विजय उच्चाटितः तदादस्तात् तलादले मयो नाम दानवेन्द्र स्त्रीपुराधिपति भगवदा पुरारिणः त्रिलोकेशं श्रीकृष्णः निर्दग्धस्व परत्रयस्तत् प्रसादल्लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते तदा अधस्तान महादले पात्रवेयानाम सर्वाणां नैकशरसाम क्रोधवसो नाम गणः बहुगतक्षक काळीयसुषेण अधिप्रधान महाभगवन्त पतत्रिराजाधिपते पुरुषवाहात् अणवरदमुत्पजमानः स्वखडत्रापत्यं सुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्तः विहरन्ति तदा अधस्तात् असादले तैतया दानवः फणयो नाम निवादकवचः कालयः हिरण्यपुरवासिन इति विबुधप्रत्यनीक उत्पत्त्या महोजसो महासाहसिनो भगवतः सकललोक अनुपापस्य हरेरेव तेजसा प्रतिहत बलावलेव विलेशयाम् इव वसन्ति ये वै सर्मयेन्द्रदुत्या वाभिर्मन्द्रवर्णाभिरिन्द्रात् विप्यते तदा अधस्तात् पाताले नागलोकपतियो वासिकी प्रमुखः संघकुलिक महासंगस्वेदधनञ्जय धृतराष्ट्र संघचूड कम्बलास्पदर देवदत्तादयो महाभोगिनो महामर्षा निवसन्ति येषामो हवै पंचसप्तदशं सदसहस्रशीर्षाणम पणासु विरचितः महामणियो रोचिष्णभः पादाल विवर निकरम स्वरोचिषा विदमन्ति श्री हरे नमः शरि नमः गोपिकार्जुनस्मरणं गोविंद गोविंद अथ पंचविंशोऽध्यायः श्रीशुकोवाच तस्य मूलदेशे 30 योजना सहस्रान्तर आस्ते या वै कलः भगवदस्तामसि समाख्यादानन्द इति सात्वतीय दृष्टदृश्ययोः संघर्षणम् अहम् इत्यभिमानलक्षणम् यम संघर्षणम् इत्याचक्षते यस्य श्रीमण्डलम् भगवतः अनन्तमूर्तेः सहस्रसरस एकस्मिन्नेव शिष्यनि क्रियमाणम् सिद्धार्थ एव लक्ष्यते यस्य वा इदं कालिनोपसं जिहेषदो अमर्ष विरचितं रुचिरप्रमत् ब्रुवोरन्तरेण साङ्घर्षणो
नामरुद्र एकादशव्यूहस्त्रयक्ष स्त्रीशिगम सोलमत्तं वयन् उदतिष्ठत् यस्याङ्घ्रिकमलयुगल युगल अरुणविशद नगमणि षण्डमण्डलेषु वहि मण्डलेष्वहि पतयः सह सात्वदर्शवैर्येकान्तं भक्तियोगेनावनमन्तः स्ववदनानि परिस्फुरत् कुण्डलप्रभामण्डितं गन्धस्थलान् आदिमनोहराणि प्रमुदितमनसः कलहो विलोकयन्ति यस्यैव हि नागराजकुमारी आशासनाना चार्वाङ्ग वलय वलसद विशद विपुल धवल सुभग रुचिरभुजम् अजितस्तम्भेषु अघुरुचन्दन कुङ्कुम पङ्गाणुलेपेनावलिम्बमानस्तत् अभिमर्शनोन्मदित हृदय महरत्वचा वेश रुचिरललित स्मितस् तत् अनुरागमतं मुदितमत विकुर्निता अरुणकरणावलोकनयन वदनारविन्दं सदृढं किलः विलोकयन्ति स एव भगवान् अनन्तगुणात्मक आदिदेव उपसंहृताम् वेगो लोहणम स्वस्तियास्ते जायमानः सुरासुरोरकं सिद्धगन्धर विद्याधर मुनिगणैर् अणवरद मदमुदित विकृत विह्वललोचनः सुललित मुखरिकामृतेन आप्यायमान स्वपार्षद विभुतं युगपदीन परिम्लान राग नवतुलसी कामोद मत्पासवेन माचन मधुकर प्रादम मधुरगीत श्रियम वैजयंत स्वाम पणमालम नीलवासा एकगुंटुलह हलग कुदी हृदय सुभग संतर भुजो भगवान माहेन्द्रो वारणेन्द्र इव कांचनीं कक्षाम उदार लीलो विवर्ति यश एवं अनुसुतः जायमानो मुमुक्षुणाम् अनादिकाल कर्म वासना क्रदितम् अविद्यामयम् हृदय ग्रन्थिं सत्रजस्तमोमयम् अन्तर्हृदयं गद आशु निर्पिणत्ति तस्यानुभावान् भगवान् स्वयं बभः नारदः सह तुम्पूर्ण सभायं ब्रह्मणः संश्लोकयामास उत्पत्तिस्थितिलय हेतवो अस्य कल्पः सत्पात्यः प्रकृतिगुणा यतिक्षया आसन् यत्र बन्धुम् अकृतं यदेकमात्मन् नानादात् कथमो वेद तस्य पद्ममूर्तिनः पुरुकृपया पवार सत्त्वं संसत्तं सत् असिद्धितं विपादयत्र यल्लिलम मृगपतिरादते आणपत्यमादातुं स्वजनमनांस्यो उदारवीर्य यन्नाम सदमनुकीर्तेयेत् अकस्मात् आर्तो वा यदि पतितः प्रलम्बनात्मा हन्त्यमः सपदि ऋणम् अशेषमन्यं क्वं शेषद्भगवतः आश्रयन् मुमुक्षुः मूर्तिनर्पितम् अणुवत् सहस्रमूर्त्नो भूकलम सखिरी सरित समुद्र सत्त्वम् आनन्त्यादनिमितं विक्रमस्य भुम्नः को वीर्यान् अधिगणयेत् सहस्रजिह्वः एवं प्रभावो भगवान् अनन्तः तुरन्तवीर्योरुगुणानुभावः मूले रसाय स्थित आत्मतंत्रो योलियाक्ष्मामस्तदये बिभर्ति येवेह द्रविरुपगन्तव्या कतयोः यदा कर्म विनिर्मिता यदोपदेशम् अनुवर्णितः कामान् कामयमानैः एतावतिर्हि राजनपुंसः प्रवृत्तिलक्षणस्य धर्मस्य विभागतये वच्चा विसतृषा यदा प्रश्नम् व्याशक्ये किमन्यत् कथयाम इति श्री हरे नमः शर्म शरण नमः गोपिका जीवनस्मरण गोविंद गोविंद अधषट्विंशाध्यायः नारकवर्णने अधषट्विंशाध्यायः अजोवाच महर्षिदेतत्रैचित्र्यं लोकस्य कथमिति ऋषिर्वाच त्रिगुणत्वात् कर्तुः सत्तया कर्म कथयः पृथक् सर्वा एव सर्वस्य तारतम्येन भवन्ति अदेदानीं प्रतिष्ठितलक्षणस्य आधर्मस्य तदेव कर्तुः सत्तायाः वैसत्रस्यात् कर्मफलं वैसदृशं भवति यः क्षणत्यविद्यया कृतकामानं तत्परिणाम लक्षण
श्रुतय सहर्षस प्रवृत्तस्तासां प्राचुर्येण अनुवर्णयिष्यामः। राजोवाच नरक नाम भगवन् किं देश विशेष अतः बहिस्त्रिलोक्या आहोस्वित् अंतराल इति। ऋषिर्वाच अंतराल एव त्रिजगत्यास्तु देशे दक्षिणस्यां मदस्तात् भूमिर्भूरिष्ठाश्च जलात्यास्याम् अग्निष्वात्तात् पितृगणः देशे स्वानम गोत्राणां परमेण समाधिना सत्य एवाशिषा आशासाना निवसन्ति। यत्र वा भगवान् पितृराजो वैवस्पतः स्वपिषयम प्राविदेश स्वपुरुष जन्तुषु संवरेदेषु यथा कर्मावत्यम दोषम् एव अनुल्लङ्घित भगवच्चासनः सगुणोद्यमं धारयति। तत्र हैगे नरहान् एकविंशतिं गणयन्ति यतस्तांस्ते राजन्नामरूप रक्षणतः अनुक्रमिष्यामस्तामिश्रो अन्धतामिश्रो रौरव महारौरव कुम्भिभागः कालसूत्रम् असिवत्रवणं सोहरमुखम् अन्तकूपः कृमिभोजन तत्र सूर्मी वज्रखण्डक शाल्मली वैतरणी भूयोधः प्राणरोध विशसनम लालपक्षः सानमेयात् अणमिवीचि रयपाणविधिः किञ्च क्षारगत्तमो रक्षो गणं भोजनः सोलप्रोध तन्त्रसुख अवडनिरोधनः पर्यावर्तनः सूचिमुखम् इत्याष्टाविंशतिर्नरक विविधयातना भूमयः। तत्रस्तु परवित्तावत्यं खलत्रान्यपहरति सहि कालभाषवद्वत्तो यमपुरुषे अधिभयानकस्तां विश्वे नरके बलान् निपात्यते अनसनान् उदपानं दण्डधाडन सन्दर्जनादिभिः यातनाभिर्यात्यमानो जन्तुर्यत्रः कस्मलम् आसादितः एकदैव मूर्छाम् उपयाति तामिश्रप्राये एवमेव अन्धतामिश्रे व्यस्तः पञ्चयित्वा पुरुषं तारादि उपयुङ्क्ते यत्र शरीरे निपात्यमानः यातनास्तो वेदनयः नष्टमतिर्नष्टदृश्यश्च भवति यतः वनस्पतिर्रुच्यमाणं मूलस्तस्मात् अन्तर्तामिश्रं तम् उपदिशन्ति। यस्ते गवा यदत् अहमिति ममेदमिति बोधद्रोहेण केवलं स्वकुटुम्बम् एव अनुदिनं प्रपुष्णादि स तदिह विहाय स्वयमेव तथाशुभेन रौरवे निपतति। यदैवामुना विहिंसितः दन्तः परत्रः यमयातना उपगतं तद एव रौरवो भूत्वा तथा तमेव विहिंसन्ति तस्मात् रौरवम् इत्याहुरिति सर्वात् अधिक्रूरसत्त्वस्य अपदेशः। एवमेव महारौरवः यत्र निपतितं पुरुषं क्रव्यादः नाम रूरवस्तं क्रव्येन खादयन्ति यः केवलं देहम्बरः यस्ते वा वक्रः पशून् पक्षिणो वा प्राणदम् अवरन्तयति तम् अवकरणं पुरुषादैरविगर्हितम् अमुत्र यमानुचराः कुम्भिभागं तप्ततैलः उपरन्तयन्ति। यस्ते पितृविप्र ब्रह्मतुक्कस कालसूत्र संज्ञके नरके आयुधयोजना परिमण्डले ताम्रमये तप्तकलेः उपवर्यतस्तथाज्ञार्काभ्याम् अधितप्यमानः अभिनिवेशितः षट्पिपासाभ्यां च दह्यमान अन्तर्बहिः शरीर आस्ते शेदः चेष्टते अवतिष्ठति परितावदिच्छ यावन्ति पशुरोमाणि तावत् वर्षसहस्राणि। यस्ते वै निजवेदपथात् अनावत्यपगतः पाखण्डं च उपगतस्तम् असिवत्रवणं प्रवेश्य कषयः प्रहरन्ति तत्र हासविदस्ततो धावमान उपयतो दारिस्तालवनासि वत्रिश्चित्यमान सर्वाङ्गो हा हदो अस्मीति परमया वेदनया मुच्यतः पदे पदे निपततिः स्वधर्मः पाखण्ड अनुगतं परमपुङ्क्ते। यस्ते वै राजपुरुषो वा अदन्त्येदण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं स पापयन्नरके अमुत्र सुखमुखे निपततिः तत्रादिबले विनिष्पृश्य मोणयवो यदि वेहिक्षुकण्ड आत्मस्मरेण स्मरयन् क्वचिन् मूर्छितः कस्मलम् उपगतो यदि वेहातृष्टदोषा उपवृत्ताः। यस्ते वै बोधानाम् ईश्वरोपकल्पितः वृत्तीनाम् अभिव्यक्तं परव्यदानां स्वयं पुरुषोपकल्पित वृत्तिर्विविक्तपरव्यदो व्यदामाचरति स परत्रान्तकूपे तत् अविद्रोहेण निपतति तत्र हासो
तैर्जन्तुभिः पशुमृगपक्षिसरीसृपैः मशगयुगामत्कुणमक्षिकादिभिर्ये के चाभितृक्तास्तैः सर्वतः सर्वतो अदृश्यमाणस्तमसि विगतनेत्रा निवृत्तिरलप्तावस्थानः परिक्रामति यथा कुशरीरे जीवः यस्त्वघवा असंविभज्यास्नादि यत्किञ्चनोपनतं मणिर् यत्किञ्चनोपनदम् अनिर्वेद पंचयज्ञो वायस संस्तुतः स परत्रः कृमिभोजनः नरकातमेः निपतति तत्र शतसहस्र योजनः कृमिकुण्ठः कृमिभूतः स्वयं कृमिभिर्येव भक्ष्यमाणः कृमिभोजनो यावत् ततः प्रहुदादो यावत् ततः प्रहुदादो अनिर्वेशमात्मानं याति यदि यश्च गभेस्तेयनः बलत्पः हिरण्यरत्नादीनिः ब्राह्मणस्य वावहरत्यन्यस्य वाणापति पुरुषस्तममुत्र राजन् यमपुरुष अयस्मयर् अग्निपिण्डैः सन्तंसस्त्वचि निष्कुशन्ति यस्त्वघवा अकम्यम स्त्रियम् अकम्यम वा पुरुषम् योषित् अभिगच्छति तापमुत्र कषय ताडयन्तस् दिग्मया सूर्म्यः लोहमय्या पुरुषमालिङ्कयन्ति स्त्रियं च पुरुषरूपया सूर्म्या यस्त्वघवैः सर्वाभिगमस्तममुत्र नर्ये वर्तमान वज्रखण्डक शाल्मलिम् आरोप्य निष्कषन्ति एत्वघवै राजन्या राजपुत्र वा अपाकण्ठ धर्मसेतुने विन्तन्ति ते सम्परेत्यः वैतरण्यां निवदन्ति भिन्नमर्यादास्तस्यां नर्य परिघाभूतायां नत्यम यादो गणिरिदस्तदो भक्ष्यमाणात्मना न वियुज्यमानश्चासुभिर्ऊह्यमाणः स्वागेन कर्मपाकम् अनुस्मरन्तो विन्मुत्रपूयसे शोणित केशनखास्तिमेधो मांसवसावाहिन्यः उपदप्यन्ते ये वै ऋषलीपतयो नष्टशौचाचार नियमस्तत्यक्तलज्जाः पशुचर्यां सरन्ति ते चापि प्रत्यपूय विन्मूत्र श्लेष्म मलापूर्णार्णवे निपतन्ति तदेव अधिबिभत्सितम् अश्नन्ति एते वै स्वगर्तपतयो ब्राह्मणातयोः मृगया विहार आदित्ये च मृगान् निघ्नन्ति वदानपि संबरेदं लक्ष्यबोधान् यमपुरुषा येषुभिर्विद्यन्ति एते वै ताम्बिका तम्बयज्ञेषु पशून् विशसन्ति दानमस्मिन् लोके वैशस नरकः पतितान् नरयपदयोः यादयित्वा विशसन्ति यस्त्वघवैः सवर्णं पाद्यं त्यजो रेतः पाययति काममोहितस्तम पापकृतममुत्र रेतकुल्यायां पादयित्वा रेतः सम्पाययन्ति एत्वघवै तस्य वः अग्निता वरदा ब्राह्मणसात्तान् वा विलुम्पन्ति राजानः राजपडा वा तांश्चापि हि परेत्य यमतोदः वज्रदंशः शवस्वानः शब्दसदानि विंशतिश्च सरवसम खादन्ति यस्त्वघवा अनृतं वदति साक्ष्ये द्रव्य विनिमये दाने वा कथञ्चित् स वै प्रेत्य नरके अविचिमद्यदर्शिरा निरवकाशे योजन सदोत्सायात् गिरिमुत्नः संवाद्यते यत्र जलमिव स्थलम् अस्मपृष्ठम् अपभासते तदवीचिमत्तिलसो विसर्जमाण शरीरो न म्रियमाणः पुनरारोपितो निबदति यस्त्वघवै विप्रः राजन्यः वैश्यवा सोमवेद तत्कलत्रं वा स्वराम द्रुतस्थो अभि वा पिबति प्रमादतस्तेषां निरयं निदानं वरसि ततः आक्रम्यास्ये वह्निना द्रव्यमाणम् आर्ष्णायसं निषिञ्चन्ति आदच यस्त्वघवः आत्मसम्भावनेन स्वयमदमो जन्मतपो विद्याचार वर्ण आश्रमवदो वरीयसो न बहुमन्येरस मृतक एव मृत्वा क्षारकत्तमे नरय अवाकशिरा निपादितो निरन्ता यातना शश्नुते यत्वै पुरुषः पुरुषमेधेन यजन्ति यश्च स्त्रियो नृपशुन् खादन्ति तंश्च ते पशव इव निखदा यमसदने यादयन्तो रक्षोगणः शोणिका इव
स्वदिदीनावदा स्वदिदीनावदाय आश्रुक्य पिबन्ति नृत्यन्ति च गायन्ति च हृष्यमाणा यदैः पुरुषादः यतिः वा अनागसो अरण्ये ग्रामे वः वैशम्भके अवर्षदाहन्नो विश्रम्भय्य जजे विष्णु सोलसत्रादिषु उपप्रोदान्ने क्रीडनकथयः यादयन्ति ते अविच्यप्रत्य यमयातनासु सोलादिषु प्रोतात्मनः शत्रुभ्यां चापि हतः खङ्ग वडादिविश्चेतस्ततस्दिक्पदण्डेन आहन्यमाण आत्मसमलं स्मरन्ते एतैः बोधान् युत्तेजयन्ति नराबुल्पणस्वभाव यतः तन्तशोकस्त्यापि प्रत्य नरके तन्तशोकाख्ये निबदन्ति यत्र नृपः तन्तशोकः पञ्चमुखाः शब्दमुखा उपसृत्य क्रसन्ति यदा विलक्षयान् एतैः अंतावडकु सोलगुहादिषु बोधनैः निरुन्तन्ति यतदा मुत्र देशु एवो उपवेश्य सगरेण वह्निनः धूमेनः निरुन्तन्ति यस्तैः अदिदीन् अप्यागतनवः गृहपदिर् आसकृत्य उपगत मंजुर् तितक्षुरिव भावेन चक्षुषा निरीक्षते तस्य चापि निरयः पापदृष्टेरक्षिणी वज्रदण्डाकृतः खङ्ग काकवडादयः रसस्योरुबलात् उत्पादयन्ति यस्तैः अद्य अभिमतिर् अहङ्कृति दिर्जक् प्रेक्षणः सर्वतः अभिविशङ्गी अर्थव्ययनाशश्चिन्तयः पशुशुष्यमाण हृदयवदनो निर्वृतिम् अनवगतो ग्रह एवार्थम् अभिरक्षति स चाभिप्रेत्य तदुत्पादनोत्कर्षण संरक्षण समरग्रह सूचिमुखे नरके निबदति यत्र वित्तग्रहम् पापपुरुषं धर्मराजपुरुषा वायः इव सर्वतो अङ्केषु सूत्रैः परिवयन्ति एवंविधा नरका यमालये सन्ति सहस्रशस्तेषु सर्वेषु च सर्वः एवाधर्मवर्तिनो ये केचिदिहोदिता अणुदिताश्चावनिपदे पर्यायेन विशन्ति तदैव धर्मानुवर्तिन इतरत्र इहदु पुनर्भवेत् अवयशेषाभ्यां निविशन्ति निवृत्तिरक्षणमार्ग आदावेव व्याख्यातः यदावन्द्येव अण्डकोशो यश्चतुर्दशदा पुराणेषु विकल्पित उपकीयते यत् भगवतो नारायणस्य साक्षान् महापुरुषस्य स्तविष्टं रूपम् आत्मा माया गुणमयम् अनुवर्णितम् अतुतः पठति शृणोति श्रावयदस्य उपकेयं भगवतः परमात्मनो आख्याह्यमपि श्रद्धाभक्ति विशुद्धबुद्धिर्वेदः श्रुत्वा तदा सूक्ष्मं रूपं भगवतो यदिः स्थूले निर्जितम् आत्मानं शनैः सूक्ष्मं धिया नयेदिति बोधवर्षसलिद् अत्रिनभ सौमत्रः पातालदिङ् नरकवाहन लोकसंस्था गीतामया दभः नृपात्पुतमीश्वरस्य स्थूलं बभुः सकलजीव निकायतामः इति श्रीमद्भागवते बोधवर्षसलित् अत्रिनभ समुद्र पातालदिङ् नरकवाहन लोकसंस्था गीतामया दभ नृपा अद्भुतमीश्वरस्य स्थूलं बभुः सकलजीव निकायताम इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां पंचमस्कन्धे नरकानुवर्णनं नाम षड्विंशोऽध्यायः इति पंचमस्कन्धः समाप्तः। हरिः ओं तत्सत्। श्री हरे नमः शर्मश्री नमः गोपिकार्जुनस्मरणं गोविन्द गोविन्द। सीतापदे राम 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 राम। श्री रामनाम संकीर्तन की जय। इधर अंजय स्कंदम पूर्ति अवधि पारा स्कंदम पारायण वल्ल। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं षष्ठ स्कंदः अथ प्रथम अध्यायः। राजोवाच निवृत्ति मार्ग आदौ भगवता यथा क्रमयोगो प्रवर्तनः ब्रह्मणा यथा संस्कृतिः प्रवृत्ति लक्षणश्चैव त्रैगुण्य विषयो मुनिः यो असौ लीन प्रकृतिर् गुणसर्ग पुनः आधर्मलक्षण नानः नरकाश्चानुवर्णितः मन्मन्त्रश्च व्याख्यातः अत्यः स्वायम्भुवो यतः प्रियव्रत उत्तानपदुर् वंशस्तच्चरितानि च त्रिवर्ष समुद्रात्रि नद्युद्दान वनस्पतिन् तरामण्डल संस्थानं बाहुलक्षणमानतः
ज्योतिषां विवरणं च यदेतम् असृजत् विभुः आधुनेह महाबाह यदेव नरः नरः नानुक्रयादनान्नेय तन्मे व्याख्यातमर्हसि। श्रीशुकोवाच न चेदि हैवावचितिः न श्रीशुकोवाच न चेदि हैवावचितिम यदां हसः कृतस्य गुर्जन्मणमुक्तिवाणिभिः ध्रुवं सविप्रत्य अर्हाणुपैति ये कीर्तिता मे भवदस्तिक्मयातनः तस्मात् परे वास्मिकः पावनिष्कृतौ यदेतन्मृत्युरविपत्यदात्मना दोषस्य दृष्ट्वा उरलाघवं यतः विषकचिकित्सेत रुचां निदानवित्ते आचवच दुष्टश्रुताप्यं यत्पापं जानन् अप्यात्मनो अहिदम् करोति वयोव्यसः प्रायचित्तमदो कथं क्वचिन् निवर्तते अभद्रात् क्वचिच्चरति तत्पुनः प्रायचित्तमदो अभर्तमन्य कुञ्जर शौचवत्। श्रीशुकोवाच कर्मणा कर्मणि कारुणास्यात्यन्तिक इष्यते अवित्वत्ताधिकारित्वात् प्रायचित्तं विमर्शनं नास्ततः पत्यमेव अन्नं जातयो अभिपपन्तिः एव नियमकृत्रा च शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण शमेन च तमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाक्बुद्धिजं तेन धर्मज्ञा श्रद्धयान्विताः शिवन्त्यकं महदपि वेणुकुल्मं विवाणलः केचित् केवल या भक्त्या वासुदेव परायणः अहं तन्वन्ति कात्स्येन निहारमेव भास्करः न तथा ह्यभवान् राजन भूयेत तप आदिभिः यदा गुरुकृष्णार्पित प्राणस्तत्पुरुष निषेवया सतृचीनो क्षयं लोके पंथक्षेमकुदोपयः सुशीला सातवो यत्र नारायण परायणः प्रायचित्तानि चीर्णानि नारायण परामुखं न निष्पणन्ति राजेन्द्र सुराकुम्भ इवापगाः सगुर्मण कृष्ण पदारविन्तयो निवेशितं तद्गुणरागियैरिह नदे यमं पाशभृतस्य तत्पडान् स्वप्ने अभी पश्यन्ति हि चीर्ण निष्कृताः। अत्र च उदाहरन्ति मिमम् इतिहासं पुरातनं तूदानां विष्णुयमयोः संवादस्तु निबोध मे कान्यकुब्जत्वच कश्चित् दासीपतिरजामलः नाम्ना नष्टचताचारो दास्या संसर्गदूषितः बन्ध्यक्ष कैदवश्चौर्यर्कर्षितं वृत्तिमास्थितः विप्रत्कुटुम्बम् असुचिर्यादयामास देहिनः एवं निवसतस्तस्य लालयाणस्य तत्सुतान् कालात्यगान् महान् राजन् अष्टाशीत्य आयुष समः तस्य प्रवेशः पुत्र दश देशं तु यो अवमः बालो नारायण नाम्नान् पितरश्च तैदो भृशं न स बत्त हृदयस्तस्मिन् अर्भगे कलभाषिणे निरीक्षमाणस्तल्लीलमुदे चरणो भृशं मुञ्चाण प्रविभन गादनं बालकस्नेह यन्त्रितः भोजयन्न पाययन् मूढो न वेद कथमन्तकं स एवं गतमानो अग्न्यो मृत्युकाल उपस्थिते मदिं चकार तनये काले नारायण मदिं चकार तनये बाले नारायणाह्वये स भाषास्तं स्त्रीन् दृष्ट्वा पुरुषां वृषधारणान् अकृतन्वोत्परं आत्मानं नेदमाहतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयं प्लाविदेन स्वरेनुच्च राजहाबाकुलेन्द्रियः यशं जम्रियमाणस्य ब्रुवद हरिकीर्तनं भर्तृनाम महाराज पार्षद सहसापदन् विकर्षदन्तर्हृदया दासीपतिमचामलं यमवृष्यान् विष्णुदुदा वारयामसुरोजसा ओचुर् निषेधितस्तांस्ते ऐवस्वत परत्सरा के यूयं प्रतिशत्तारो धर्मराजस्य शासनम् अस्य वा कुदा आयातः कस्मात् अस्य निषेधते किं देव उपदेवा वा यूयं किं सिद्धसत्तमः सर्वे पद्मबला साक्षः पीतकौसेयवाससः किरीटिनः कुण्डलिनः लसत्पुष्करमालिनः सर्वे चरणोत्तमयसः सर्वे चारुचतुर्भुजः धनुर्निशङ्कासि कदा शङ्खचक्राम्बुजश्रियः दिशो विदुमरालोकाः कुर्वन्त स्वेन रोचिषां किमर्थं धर्मफलस्य किङ्करान्नो निषेधते। श्रीशुकोवाच इत्युक्ते यमदस्तैर्वासुदेवोक्तकारिणः तान् प्रत्युचुः प्रहस्येदं मेघनिखातया गिरा विष्णुदुतावचुः योऽयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूत धर्मस्य नस्तत्त्वं यश्च धर्मस्य लक्षणं कालं स्वित्तत्र यदि दण्डः किं वा स्यः स्थानमीप्सितं दण्ड्या किं कारिणः सर्वे आहुस्वित्ते कदिचिन्नृणां यमदुतावचुः वेद प्रणिहितो यधर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायण साक्षात् स्वयंभुरिति सुश्रम येन स्वतां यमि भावा रजसत्त्वतमोमयाः प्रणनाम क्रियारूपैर्विभाव्यन्ते यथा ततं सूर्याग्निकं मरुद्गावः सोमसन्ध्याहनि दिशः कं गुः कालो धर्म यदि ह्येदे दैह्यस्य साक्षिणः एतदधर्म विज्ञातः स्थानदण्डस्य सुयुज्यते सर्वे कर्माणरोधनः दण्डमर्हन्ति कारिणः सम्भवन्ति हि वक्त्राणि विपरीतानि चाणकाः कारणं गुणसंगो अस्ति देहवान् न कर्मकृत् येन यावान् यदा धर्मोपेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावतमुत्रभि यदेह देवप्रवरस्त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्यात् तथान्यत्र अनुमीयते वर्तमानान्ययो कालः गुणाभिज्ञापको यत एवं जन्मान्ययोरेतत् धर्माधर्म निदर्शनम् मनसैव पुरे देवः पूर्वरूपं विपश्यति अनुमिमं सद्या पूर्वं मनसा भगवानजः यदाक्षस्तमसः युक्त उपास्ते व्यक्तमेव हि
न वेदः पूर्वम् अपरं नष्टजन्मस्मृतिस्तदा पंचभिः कुरुते स्वात्तानं पंचवेदात् पंचभिः एकस्तु षोडशेन त्रिण स्वयं सप्तदशो अश्नुते अधिदत्त षोडशकलं लिंगम शक्ति त्रयं महत् तत् अनुसंस्कृतिं वंशे हर्षशोभ भयातिदां देह्यज्ञः अजित षट्वर्गं नेच्छन् कर्माणि कार्यते कोशगार यवात्मानं कर्मणः आचाद्य मुह्यते न हि कश्चित् क्षणमपि जातुः तिष्ठत्य कर्मकृत् कार्यते ह्यवशः कर्मः गुणैः स्वाभाविकबलात् लब्ध्वा निमित्तमव्यक्तं व्यक्तं भवत्युत यदा योनि यदा बेजन् स्वभावेन बलयस एष प्रकृतिसङ्कीर्णः पुरुषस्य व्यपद्ययः आसीत् स एव न चिरात् एष सङ्गात् विलीयते अयं हि श्रुतसम्पन्नः शीलवृत्तगुणालयः तदो मुद्रतान्तः सत्यवान् मंत्रवित् शुचिः गुर्वाग्नि आदिदिवृत्तानां शुश्रूषु निरहङ्कृतः सर्वबोधसोत्सादरमिदवाक् अणसूयकः एकदासो वनं त्यातः पितृसन्देशकृतध्वजः आदाय तदा आवृतः फलपुष्पसमित्कुशान् तदर्श कामिनं कञ्चित् चूत्रं सह भुजस्यया वित्तच्च मधुमैरेयं मदाहुर्निधनेत्रया मत्तया विस्लदन्निव्या व्यवेदम निरपत्रपम क्रीडन्तमनु कायन्तं हसन्तं अणयान्तिके रश्वातम कामलिप्तनः बाहुनः परिरम्भितां जहाम हृच्यवसम सहसैव विमोचितः स्तम्भयन् आत्मनात्मानं यावत् सत्त्वं यथा श्रुतं न शशाक समाताद मनो मदनवेविदम तन्निमित्त स्मरव्याज बृहग्रस्तो विचेतनः तामेव मनसा ध्यायन् स्वधर्मार्थे प्ररामः तामेव दोषयामास पितृयेनार्तेन यावदा क्राम्यर्मनोरमैः कामैः प्रसीदेत यथा तथा विप्रां स्वबाध्यम् अप्रौढां कुले महदिलम्पितां यशसज्जा आचिरात् पापः स्वैरिण्या अपाङ्गवित्ततिः यतस्ततश्चोपनिन्ये न्यायदो धनम् पवारास्यः कुटुम्बिन्यः कुटुम्बं मन्दतीरयं यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्यगर्हितः अवर्तत चिरं कालम् अहायुरसुचिर्मलात् तादयेन दण्डपाणिः सकाशं कृतकिल्पिषं नेष्यामाकृतनिर्वेशं यत्र दण्डेन श्रुत्यति इति श्रीमद्भागवते महापुराणे संहितायां षष्ठस्कन्धे आचार्यवाक्यानि प्रथमोऽध्यायः शरणमः गोपिकाचरणस्मरणं गोविन्द गोविन्द जय जयकांत जय जय राम राम आंजनेय स्वामी की जय अदत्तृतीय अध्यायः शिशुवाच एवं ते भगवत्तोदां यमदूताभिभाषितम् उपदार्यात् तान् राजन् प्रत्याहुर्णय कोविदाः विष्णुदूता उचो अहो कष्टं धर्मतृषाम् अधर्मः स्पृशते स्वापां यत्र अतन्तेषु अपापेषु यत्र अतन्तेषु अपापेषु दण्डो ये त्रियदे व्रता प्रजानां पितरो ये च शास्त्रः साधवः समाः यदि स्यात्तेषु वैषम्यं कम्यान्ते शरणं प्रजाः यच्चदाचारदिशयनितरस्तत्तदीहते स यत् प्रमाणं कृते लोकस्तदनुवर्तते यस्याङ्केशर आदायः लोकः स्वपिति निर्वदः स्वयं धर्मम् अधर्मं वा नहि दे वेद सदा पशुः सकलं जर्पितात्मानं कृतमैत्रमचेतनं यशम्बनीयो बोधानं सकृणः द्रोक्तुमर्हति अयं हि कृतनिर्वेशो जन्मकोट्यः समपि यत्याजहार व्यवशो नाम स्वस्तेनं हरेः येदेनैव शकोनो अस्य कृतमस्यातः निष्कृतं यदा नारायणा येदि जगात चतुरक्षरं स्तेन सुरापमित्र तर्क ब्रह्म गुरुतल्पगः श्रीराजपितृगो हन्ता ये च पातिकिनो अपरे सर्वेषाम् अप्यगवताम् इदमेव सुनिष्कृतम् नाम व्याकरणं विष्णु यदस्तत्विषया मतिः न निष्कृतिर्उदितिर्ब्रह्मवादिभिः तदा विशुद्ध्यहवान् व्रतादिभिः यदा हरेर्नाम पदेरुदाहृतस्तदुत्तम श्लोक गुणबलम्पकं नैकान्तिकं तत्कृते अपि निष्कृतेः मनः पुनर्दावति चेत् सत्पदे तत्कर्म निर्हारम् अभिप्सतां हरेर्गुणानुवाद कलसत्पभावनः अदिनमापणयत्
तदा शेषागनिष्कृतम यदसौ भगवन्नाम म्रियमाणः समग्रहित सांगित्यं पारिहास्यं वास्तवं हेरणम एव वैकुंठ नाम ग्रहणम अशेष अगहरम विदुः पतितः स्खलितो भक्तः संदष्टस्तप्त आहतः हरि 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 इत्यावशेनः पुमान्नार्हदीयातनं गुरुणां च लघूणां च गुरुणी च लघुनी च प्रायश्चित्तानि पापानां ज्ञात्वक्तानि महर्षिभिः तैस्तानि यकानि भूयन्ते दवो दान जपादिभिः नाधर्मजं तत्तदिगं तथाभिशाङ्गिरि सेवया अज्ञान तदवा ज्ञानत् उत्तम श्लोक नाम यत् संगीतमहं पुंसतः हेतेदो यदा नलः यदा कदं विद्यतमम् उपयुक्तं यथोच्चया अचानतो अप्यात्मगुणं कुर्यान् मन्द्रो अप्युदाहृदः शिशुवाच दयेव दयेव सुविनिर्णय धर्मं बाहवतं तपः तं याम्य पाशान् निर्मुच्य विप्रं मृत्युरमुमुचत् यदि प्रत्ययदा याम्यः ततः ज्ञात्वा यमान्तिके यमरक्तिः यदा सर्वम् आचचक्षुर् अरिन्तम अरिन्तम हम रखते हैं तेदा सर्वम आचचक्षुर अरिन्दम पूजापाशात् विनिर्मुक्तः गदभिः प्रकृति गदः भवन्ति सरसा विष्णुः श्रीकरण दर्शनोत्सवः तं विवक्षम् अभिप्रत्य महापुरुष किङ्करः सहसा पश्यदस्तस्य तत्रान्तर्तदिरे अणग जला अचामिल अप्यदाकर्ण्यः तोदानं यमकृष्णयोः अप्यदाकर्ण्य तोदानं यमकृष्णयोः धर्मं बाहवतं सत्यं त्रैविध्यं च गुणाश्रयं भक्तिमान भगवत्याशु माहात्म्य श्रवणात् हरेः अनुदाभ महानासित् स्मरतो अशुभमात्मनः अहमे परमं कष्टम् अभूत् अविजितात्मनः येन विप्लावितं ब्रह्म वृषल्याम जायता आत्मना दिङ्मामिकर्हितं सद्भिर्दुष्कृतं कुलखज्जलं यत्वा बालं सदिं यो अहं स्वरापम् असदिमहं वृत्तावणादो पितरहो नान्यपन्तु तपस्विनो हहो मयादनः त्यक्ता अखदग्नेन नेचवत् स्वाहं त्यक्तं पदिष्यामि नरके वृषधारणे धर्मक्न कामिनि यत्र विन्तन्ति यमयातनाः किमिदं स्वप्नाः स्वित् साक्षात् दृष्टिमिहात्पुतं त्वयादः अत्यते ये माम व्यकर्षन् पाशबाणयः अतिक्त्वा कदाचित्तश्चत्वारश्चारदर्शनः यमो च यन्नीयमाणं बद्ध्वः पाशरथोपवः अदा विद्मे दुर्भगस्य विपुतोत्तमदर्शने भवितव्यं मङ्गलेन चेनात्मन् मे प्रसिद्धति अन्यथा म्रियमाणस्य नासुचिर्वृषलीपतेः वैकुण्ठनामग्रहणं जिह्वा वक्तुमिहार्हति क्व चाहं कितवः ब्रह्मज्ञ निर्मत्रवः क्व च नारायण इत्येतत् भगवन्नाम मङ्गलं स्वाहं तथा यदिष्यामि यदचित्तेन्द्रियाणि लः यदनभूय आत्मनमन्ते तमसि मज्जये विमुच्य तमिमं बन्धम् अविद्या कामकर्मजं सर्वबोधसुखशान्तमैत्रकरुणात्मवान् मोचये कृस्तमात्मानं योषन्मय्या आत्ममायया विक्रीडितो ययैवाहं क्रीडामृगैवातमः ममाहमिति देहादौ हित्वामित्यार्थदिर्मदिम् दास्य मनो भगवतिः सुत्तं तत्कीर्तनादिभिः शेषुवाच इति जातसु निर्वेदः क्षणसङ्ख्येन साधुषु गङ्गात्परमवेयाः मुक्त सर्वाणुपन्तनः सदस्मिन् देव सदन आसीनः योगमाश्रितः प्रत्यहृदेन्द्रियक्रामः वियोजमन आत्मनि तदो गुणप्यात्मनं वियोज्य आत्मसमाधिना योजः भगवद्धाम्नि ब्रह्मण्यनुभवात्मनि यत्युपारदं यर्हि उपारददिस् तस्मिन् अत्राक्षित् पुरुषानुपरः अवलप्य बलप्तान् प्राक्पपन्ते सरसावत्तजः यत्वा कलेवरन्त्यत्य गङ्गायां दर्शनादनो सत्यस्वरूपं चक्रुहे भगवत् पार्श्ववर्तिनां साहं विहाय सा विप्र महापुरुषगङ्गरिः हैमं विमानमारुह्य ययो यत्र श्रियपदिः एवं स विप्लाविद सर्वधर्मा दास्यापदिः पतितः गर्ह्यकर्मणा निबध्यमानो नरयः क्षतव्रतः सत्यविमुक्तो भगवन्नाम गृह्णन् नाद परम कर्म निबंध कीर्तनम मम क्षतं तीर्थ पदानि कीर्तनात् न यत्पुनः कर्मसु सज्जते मनः अजस्तमप्यं कलिलं तदोऽन्यतां ये एवं परमं मुख्यम् इतिहासम् अगावहं शृणुयात् श्रद्धया युक्तः यश्च भक्त्यानुकीर्तयेत् नवेश नरकं व्याधिः नेक्षितो यमकङ्करैः यद्यप्यमङ्गलो मर्त्य विष्णुलोके महीयते यद्यप्यमङ्गलो
मर्त्य विष्णुलोके मह्येदे म्रियमाणः हरेर्नाम गृणन पुत्रोपचारितम् अजामिल अप्यकत्ताम किं पुनः श्रद्धया गृणन्। श्री हरे नमः श्री हरे नमः श्री हरे नमः गोपिकार्चन स्मरण गोविंद गोविंद। अथ तृतीय अध्यायः। राजोवाच निशम्य देवस्वपडोपवर्णितं प्रत्याह किं तान् प्रति धर्मराजः एवं सदज्ञो विहदान् मुरारे नैदेशिकर्यस्य वशे जनो यमस्य देवस्य न दण्डपङ्कः कृतश्चनश्चे श्रुतपूर्व आसीत् एतन्मुने दृश्यते लोकसंशयं न हि त्वदन्य इति मे विनिश्चितम्। शिशुवाच बहुपुरुषैराचन् यां यः प्रतिहदोद्यमः पदिं विज्ञापयामासु यमं संयमने पदिम्। यमदूतौछो कति सन्देह शास्त्रः जैवलोकस्य वै प्रभो त्रैविध्यं कुर्वतः कर्म बलाभिव्यक्तिहेतवः यदि स्युर्बहवो लोके शास्त्रः दण्डतारिणः कस्य स्यादं न वा कस्य मृत्युश्चामृतमेव वा किन्तु शास्त्र बहुत्वे स्यात् बहुनामिह कर्मिणां शास्त्रत्वम् उपचारो हि यदा मण्डलवर्तिनां हतस्त्वमेको बोधानां स्मरणम् अधीश्वरः शास्त्रदण्डतरो नृणां शुभाशुभ विवेचनः तस्य देवे हेतुः दण्ड न लोके वर्तते अधुना चतुर्भिर अद्भुतैः सिद्धिराज्ञाते विप्रलम्बिता नीयमानं तथा देशात् अस्माभिर्यातनागृहान् तथा देशात् अस्माभिर्यातनागृहान् यमचेन्न पातिकिनम चित्वः पाषाण प्रसह्यते तांस्ते वेदमिच्छामो यदि न मञ्जसे क्षमं नारायणत्याभिहिते मा वैः इत्यायुर्त्रदम। शिशुवाच इति देवस्य अपृष्टः प्रजा संयमनो यमः प्रीतः स्वदूतान् प्रत्यः स्मरण पादाम्बुजं हरेः। यमोवाच परो मदञ्जो जगदस्तस्तुषश्च बोधं प्रोदं पडपत्यत्र विश्वं यदं सदास्यः स्थितिजन्मनाशा नस्योदवत् यस्य वसेच्च लोकः यो नामभिर्वाचि जनान्निजायां बत्तादि तन्त्यामिव तामभिर्गाः यस्मै बलिन्त इमे नाम कर्म निबन्त बत्तचकिता वहन्ति अहं मह्यन्तु निर्तिः पशयतः सोमः अग्निरीश पवनार्को विरिञ्चः आदित्य विश्वे असवाद सत्यः मरुद्गणा रुद्रगणा संसिताः अन्यचये विश्वसुजो अमरेश ऋग्वादिगः अस्पृष्ट रजस्तमस्काः यस्येहिदं न विदुः स्पृष्टमायः सत्त्वप्रधाना अभिकिं तदन्ये यमेन गोविरमणसा सुबिर्वा तदा गिरः वासुप्रदो विचक्षते आत्मनमन्दहति सन्दमात्मनाम चक्षुर्यदि वा कृतयस्ततः परम चक्षुर्यदि वा कृतयस्ततः परम तस्यात्मतन्त्रस्य हरिरधीशितुः परस्य मायाधिपतेर्महात्मनः रायनतो दाहि कविः मनोहरश्चरन्ति तत्त्वगुणस्वभावः बोधानि विष्णुः सुरपूजितानि दुर्दर्शलिङ्गानि महात्पुदानि रक्षन्ति तद्भक्तिमद परेभ्यः मत्तश्च मत्यानद सर्वतश्च धर्मं तु साक्षात् बहुप्रणीतं न वै विदर्दृशयो नाभिदेवः न सिद्धमुख्य असुर मनुष्यः कुतश्च विद्याधरचारणादयः स्वयंभो नारद शम्भुः कुमारः कपिलो मनुः प्रह्लादो जनको भीष्मो बलिर्वैयासिकिर्वयं त्वादशैते विजानीमः धर्मं बाहवदं बडाः गुह्यं विशत्तं दुर्बोधं यः ज्ञात्वामृतम् अश्नुते एतावनेव लोकेऽस्मिन् पुंसां धर्मं परस्परतः भक्तियोगो भगवतिः तन्नाम ग्रहणादिभिः नामोच्चारणमाहात्म्य हरे पश्यति पुत्रकः अजामिलाभि येनैव मृत्युपाशात् अमुच्यते एतावदाळम् अगनिर्हरणाय पुंसां संकीर्तनं भगवतो गुणकर्मणाम्नाम् एतावदाळम् अगनिर्हरणाय पुंसां संकीर्तनं भगवतो गुणकर्मणाम्नां विकृष्य पुत्रमहवान् यथाचामिलोऽपि नारायण येदि म्रियमाण याय मुक्तिं रायन वेदतरितं न महाजनो अयं देव्या विमोहितमदिर्बद माययालम श्रय्यं जलीकृतमदिर् मधुपुष्पितायां वैतानिके महति कर्मणि युज्यमानः एवं वर्षः श्रीयो भगवत्यनन्तः सर्वात्मना विदधतेः खलु भावयोगं देवेन दण्डमर्हत्यत यत्यमीशां स्यात् पादकं तदपि हन्त्युरुगाय बाधः दे देवसिद्धपरिगीत पवित्रकाला ये साधवः समत्रुषः भगवतो प्रपन्नः तान् रोपसीदत हरिर्गदया अभिगुप्तान् नैषां वयं न च वयः प्रभवामतन्ते तानानयत्वम् असदो विमुखानुमुखन्त पातालविन्त मकरन्तरसात् अजस्रं निष्किञ्चन हे परमहंसकुलैः रसज्ञैः तानानयत्वम् असदो विमुखानुमुखन्त पातालविन्त मकरन्तरसात् अजस्रं निष्किञ्चन हे परमहंसकुलैः रसज्ञैर्जुष्टात् हे नदय पद्मनि बद्धतृष्णान्
तानाणयत्वम् असदो विमुखान् मुखन्तु पादारविन्दमकरन्द रसात्याजश्रम निष्किञ्चन हे परमहंस गुण हे रसक्ति हे दुष्टाद् हे नरे वत्मनि बत दृष्टान् लक्ष्मण भक्ति भगवत गुणनाम देयम चेतस्य न स्मरते तच्चरणारविन्दं कृष्णाय नो नमदि यच्चर एकदापि तानाणयत्वम् असदो अखदल विष्णुकृत्यान् तक्षम जतां स भगवान पुरुष पुराणः नारायण स्वपुरुषे यत्सत्कृतं नः स्वाणमहो न विदुषाम अचिदाञ्जले नमः शान्तिर्गरीयसे नमः पुरुषाय भुम्ने अस्मत् संकीर्तनं कृष्ण जगन्मंगल महामहसं महदामपि कौरव्यः विद्यैकान्तिकं निष्कृतिं शृण्वतां प्रणदाम वेजान उत्तमानि हरिर्मुहुः यदा सुजातया भक्त्या सुत्येनात्मा रजव्रतादिभिः कृष्णाङ्ग्रि पद्मपदुलिन् न पुनर्विशिष्ट माया गुणेश रमेद विचनापकेशु अन्यस्तु कामहद आत्मरजः प्रमाष्टुमेहेद कर्म यद एव रजपुणस्यात् अन्यस्तु कामहद आत्मरज प्रमाष्टुमेहेद कर्म यद एव रजपुणस्यात् एतत्सु कथितम् भगवन् महित्वं संस्कृत्य विस्मृतियो यमकिङ्करास्ते नैव अच्युताश्रय जन्म प्रदेश संक्रमण नष्टं च विप्यति ततः प्रदेश स्मराजन्य यदि कासमेमं गुह्यं भगवान् कुम्भसम्भवः खतिकामासमलिहासीनो हरिमच्चयन् इति श्रीमद्बाहुल्य महापुराण परमहंस संहितायां षष्ठस्कन्धे यमपुरुष संवादे तृतीयाध्यायः श्री हरिनम शरण नमः गोपिका जीवनस्मरण गोविन्द गोविन्द கொஞ்சம் நிறுத்திப்போம். சரி, இது படிச்சுட்டு வந்து அத சதுர்த்தாத்தியாய ராஜவாச்ச தேவாசுரநாம் சத்கநாகாணம் பக்ஷிணாம் சாமசிகஸ்தயா प्रोक्तो यस्तस्वायंभुवन्तरे शरणम शरणम गोपिका जीवनस्मरण गोविंद गोविंद जय जनगात स्मरण जय जय राम राम स्वामी की जय राम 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 राम।